गणपतये नमः। हम हनुमते रुद्रात्मकाय हुं फट। ॐ नमः शिवाय। ॐ नमः श्री अर्धनारीनटेश्वराय। ॐ त्र्यंबकै जजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बंधनान् मृत्योर्मुक्षीय मामृतात्। या देवी सर्वभूतेषु लक्ष्मी रूपेण संस्थिता नमस्तस्यै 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 नमो नमः। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ नमः श्री दत्तगुरवे नमः। ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे हरे राम हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे। हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे। अथ श्री गणपत्यथर्वशीर्ष प्रारंभः। ओम श्री गणेशाय नमः। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरंगैस्तुष्टुमांसस्तनूभिर्यशेम देवहितं यदायुः। ओम स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ओम शान्तिः शान्तिः शान्तिः। अथ श्री गणेशाथर्वशीर्षं व्याख्यास्यामः। ओम नमस्ते गणपतये। त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतौ वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानूचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वं आनन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तौ जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लयमेष्यति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्त्वं रुद्रस्त्वमिन्द्रस्त्वम् अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवस्वरो।
गणादिं पूर्वमुच्चार्य वर्णादिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितन्तारेण रुद्धम् एतत्तवमनुस्वरूपम् गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्तिरूपम् बिन्दुरुत्तररूपम् नादः सन्धानं संहिता सन्धिः सैषा गणेशविद्या गणकऋषिः निच्छ्रुद्गायत्री छन्दः गणपतिर्देवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्तैर्बिभ्राणं मूषकध्वजं रक्तल्लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनन्दे वैं जगत्कारणमच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः एतदथर्वशीर्षंयोधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नैर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापात् प्रमुच्यते सायमधीयानो दिवसकृतं पापं नाशयति प्रातरधीयानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षैञ्च विन्दति इदमथर्वशीर्षमशश्रायन देयं यो यदि मोहाद्दास्यति स पापीयान् भवति सहस्रावर्तनात् यं यं काममधीते तं तमनेन साधयेत् अनेन गणपतिम् अभिषिञ्चति स वाग्मी भवति चतुर्थ्यामनश्नैञ्जपति स विद्यावान् भवति इत्यथर्वणवाक्यं ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दुर्वाङ्कुरैर्यजति स वैश्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साज्यसमिद्भिर्यजति स सर्वल्लभते स सर्वल्लभते अष्टौ ब्राह्मणान् सम्यक् ग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमासन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति य एवं वेद इत्युपनिषत् ॐ सहनावतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्णुवांसस्तनूभिर्व्यशेम देवहितं यदायुः ॐ स्वस्ति नैन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्ति शान्तिशान्तिः इति श्रीगणपत्यथर्वशीर्षं समाप्तम्। ॐ श्रीगणेशाय नमः। गजवदनौ शिखिवाहौ श्रीदुर्गौ सद्गुरुञ्च निजपितरौ नत्वा सप्तशतीयां कुर्वेऽनुष्ठानपद्धतिं सुलभां सामन्तवाटिकापूर्वासीः श्रीकृष्णशर्मणा क्रियते पद्धतिर्यथामतिविचारदुर्गामहोदधिग्रन्थं श्रीदुर्गाप्रीत्यर्थं परोपकृतये च पद्धतिं कुर्वे अस्यामधिकं न्यूनौ सन्तः संशोधयन्तु वै दयया। अथ सप्तशती विधिः। अथ साधकः कृतमङ्गलस्नानतिलकनित्यविधिः। प्राङ् मुख आदा वाचा मे यथा ॐ ऐं आत्मतत्त्वं शोधयामि नमः। ॐ ह्रीं विद्यातत्त्वं शोधयामि नमः। ॐ क्लीं शिवतत्त्वं शोधयामि नमः। ॐ ऐं ह्रीं क्लीं सर्वतत्त्वं शोधयामि नमः। ततः पवित्रपाणिः प्राणायामं कुर्यात् यथा मूलमन्त्रेणेड्या वामनासया वायुमापूर्यकुम्भके चतुर्वारं मूलं पठित्वा द्विवारं मूलमुच्चरन् पिङ्गलया दक्षिणासया रेचयेत् इति। ततः श्रीगणेशगुर्वादिन्नत्वा सुमुखश्चेत्यादिदेशकालसङ्कीर्तनान्ते नित्यपाठसङ्कल्पो यथा अस्माकं सर्वेषां सकुटुम्बानां
क्षेमस्थैर्यायुरारोग्यैश्वर्याभिवृद्ध्यर्थं समस्तमङ्गलावाप्त्यर्थम् अत्रिगोत्रायाः नीलकान्तिनाम्न्याः अहं मम कुटुम्बीयानां तथा देवी भक्तजनानां श्रीजगदम्बाप्रसादेन सर्वापन्निवृत्तिसर्वाभीष्टफलावाप्तिधर्मार्थकाममोक्षचतुर्विधपुरुषार्थसिद्धिद्वारा श्रीमहाकाली महालक्ष्मी महासरस्वती तुळजा भवानी देवता प्रीत्यर्थम् आभिचारपीडा परिहारार्थं शत्रुपीडा परिहारार्थञ्च व्यवसायेषु सुयशसिद्ध्यर्थं सर्वारिष्टशान्त्यर्थं भूतप्रेतपिशाचादिपीडापरिहारार्थम् पित्तव्याधिनाशपूर्वकं क्षिप्रारोग्यावाप्तिद्वारा श्रीमहाकाली महालक्ष्मी महासरस्वती तुळजा भवानी दुर्गा प्रीत्यर्थम् अपमृत्युपरिहारपूर्वकमायुरभिवृद्धिद्वारा शत्रुपराभवपूर्वकं वशीकरणसिद्धिद्वारा गृहपीडानिवारणपिशाचोपद्रवादि सर्वानिष्टनिवारणपूर्वकं क्षेमायुः सकलैश्वर्यसिद्धिद्वारा श्रीजगदम्बा महाकाली महालक्ष्मी महासरस्वती स्वरूपिणी तुळजा भवानी त्रिगुणा आत्मिका मुककुलदेवता प्रीत्यर्थं कवचार्गला कीलकपठन निवारण मंत्राष्टोत्तरशतजप रात्रि सूक्त पठन पूर्वकं देवी सूक्त पठन निवारण मंत्राष्टोत्तरशतजप रहस्य त्रय पठनांतं श्रीचंडी सप्तशत्या पाठं करिष्ये तदंगत्वे नादौ संक्षेपत आसन विधिभूषुद्ध्यादि कर्म दीपस्थापन पूजनौ श्री सप्तशती पूजनौ रहस्योक्त यंत्रस्त प्रधान देवता पूजनन तंत्रोक्त निवारण यंत्रस्त प्रधान देवता पूजनौ वापायसेन इक्षुखंड कूष्मांडाद्यन्यतम फलेन वा पूजांग बलिदानैंच सकल शाप प्रतिबंध निवृत्तये तंत्रोक्त शापोद्धार मंत्रस्य सप्तवार जपम इष्टफल सिद्धि प्रतिबंध निवृत्त वृत्तये तंत्रोक्तोत्कीलन मंत्रस्य पाठादौ पाठान्ते च एकविंशत्येकविंशति संख्या जपञ्च करिष्ये आदौ निर्विघ्नता सिद्ध्यर्थं महागणपतिस्मरणौ सद्गुरुपादुकास्मरणञ्च करिष्ये गणानान्त्वा शौनको गृत्समदो गणपतिर्जगति निर्विघ्नता सिद्ध्यर्थे महागणपतिस्मरणे विनियोगः वक्रतुंड महाकाय सूर्यकोटिस्समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सिद्धिबुद्धिशक्तिसहित श्री महागणपतये नमो नमः निर्विघ्नं कुरु इति ततः ओम नमो गुरुभ्यो गुरुपादुकाभ्यो नमः परेभ्यः परपादुकाभ्यः आचार्य सिद्धेश्वर पादुकाभ्यो नमोस्तु लक्ष्मी पतिपादुकाभ्यः श्री गुरु परम गुरु परमेष्टि गुरु सद्गुरु पादुकाभ्यो नमो नमः इति श्री महागणपतिं सद्गुरुत्रयञ्च प्रणमेत ओम श्री गुरुदेव दत्त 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 अथासन विधि ही स यथा आसनाधो जलादिना त्रिकोण विलिख्य ओम ह्रीं आधार शक्ति कमलासनाय नमस्करोमि इत्याधार शक्तिं संपूज्य तदुपर्यनुद्विघ्नता करंकुश कम्बलाद्यन्यतममासनमास्तीर्य पृथ्वीति मंत्रस्य मेरुपृष्ठ ऋषिः कूर्मो देवता सुतलैं छन्दः आसने विनियोगः ओं पृथ्वी त्वयाधृता लोका देवी त्वं विष्णुनाधृता त्वयिञ्च धारयमान देवी पवित्रं कुरु चासनम् इत्याधार शक्तिं संप्रार्थ्य ओं भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् इत्यासनं संप्रोक्ष तदुपरि प्राङ्मुख उदङ्मुखो वा उपविश्य ओं अनन्तासनाय नमः ओं कूर्मासनाय नमः ओं विमलासनाय नमः ओं पद्मासनाय नमः ओं योगासनाय नमः ओम आधार शक्त्यै नमः
ಔಂ ದುಷ್ಟ ವಿದ್ರಾವಣ ನೃಸಿಂಹಾಸನಾಯ ನಮಃ ಔಂ ಮಧ್ಯೆ ಪರಮ ಸುಖಾಸನಾಯ ನಮಃ ಇತಿ ನತ್ವಾ ಇತ್ಯಾಸನ ವಿಧಿ ಅಥ ಬಾಹ್ಯಭೂತ ಶುದ್ಧಿ ಔಂ ಅಪಸರ್ಪಂತು ತೇ ಭೂತ ಯೇ ಭೂತ ಭೂಮಿ ಸಂಸ್ಥಿತಾಃ ಯೇ ಭೂತ ವಿಘ್ನಕರ್ತಾರಸ್ತೇ ನಶ್ಯಂತು ಶಿವಾಜ್ಞೆಯ ಔಂ ಅಪಕ್ರಾಮಂತು ಭೂತಾನಿ ಪಿಶಾಚ್ಯಾಃ ಸರ್ವತೋ ದಿಶನ್ ಸರ್ವೇಷಾಂ ವಿರೋಧೇನ ಜಪಕರ್ಮ ಸಮಾರಭೆ ಇತಿ ಭೂತಾನ್ಯುತ್ಸಾರ್ಯ ತೀಕ್ಷ್ಣ ದಂಷ್ಟ್ರ ಮಹಾಕಾಯ ಕಲ್ಪಾಂತ ದಹನೋಪಮ ಭೈರವಾಯ ನಮಸ್ತುಭ್ಯಮನುಜ್ಞಾನ್ ದಾತುಮರ್ಹಸಿ ಇತಿ ಭೈರವಾನುಜ್ಞಾಂ ಗೃಹಣೀಯಾತ್ ಅತ ಸ್ಥಳ ಶುದ್ಧಿ ಚತುರ್ದ್ವಾರಂ ದೇವತಾ ಮಂಡಪಂ ವಿಚಿಂತ್ಯ ವಾಮತೋ ಗುಂಗುರುಭ್ಯೋ ನಮಃ ದಕ್ಷಿಣತೋಭಂ ಭದ್ರಕಾಲ್ಯೈ ನಮಃ ಉಪರಿಷ್ಟಾತ್ ಗಂಗಣಪತಯೈ ನಮಃ ಇತಿ ದ್ವಾರ ದೇವತಾ ಸಂಪೂಜ್ಯ ಅಥ ವಿಘ್ನೋತ್ಸಾರಣಂ ಆತ್ಮರಕ್ಷಣೈಂಚ ಯಥಾ ಮೂಲಂ ಔಂ ಐಂ ಹ್ರೀಂ ಕ್ಲೀಂ ಚಾಮುಂಡಾಯೈ ವಿಚ್ಚೇ ಪಠನ್ ದಿವ್ಯ ದೃಷ್ಟ್ಯವಲೋಕನೇನ ದಿವ್ಯಾನ್ ವಿಘ್ನಾನುತ್ಸಾರಯಾಮಿ ಔಂ ಫಡಿತಿ ಪ್ರೋಕ್ಷಣೇನ ಅಂತರಿಕ್ಷಾನ್ ವಿಘ್ನಾನುತ್ಸಾರಯಾಮಿ ಔಂ ಫಡಿತಿ ವಾಮಪಾದ ಪಾರ್ಷ್ಣಿಘಾತೇನ ಭೌಮಾನ್ ವಿಘ್ನಾನುತ್ಸಾರಯಾಮಿ ಔಂ ಅಸ್ತ್ರಾಯ ಫಟ್ ಇತಿ ತಾಲತ್ರಯೇಣ ದಿಗ್ಬಂಧನಂ ಕೃತ್ವಾ ಔಂ ನಮಃ ಸುದರ್ಶನಾಯ ಅಸ್ತ್ರಾಯ ಫಟ್ ಇತಿ ಮಂತ್ರೇಣ ಛೋಟಿಕಯಾ ವನ್ಯ ಪ್ರಾಕಾರತ್ರಯಂ ವಿಭಾವ್ಯ ಭೂಶುದ್ಧ್ಯಾದೀನಿ ಕುರ್ಯಾತ್ ಅಥ ಭೂಶುದ್ಧಿ ಗಾಯತ್ರ್ಯಾ ಪ್ರಾಣಾನಾಯಮ್ಯ ಹುಂ ಇತಿ ಬೀಜೇನ ಕುಂಡಲಿನೀ ಮುತ್ಥಾಪ್ಯ ಹೃದಿ ಸ್ತನ್ ದೀಪಕಲಿಕಾಕಾರೈಂ ಜೀವಂ ಔಂ ಹಂಸಃ ಇತಿ ಮಂತ್ರೇಣ ಬ್ರಹ್ಮಣಿ ಸಂಯೋಜ್ಯ ಸ್ವವಾಮಕುಕ್ಷೇ ಸ್ಥಂ ಪಾಪಪುರುಷಂ ಧ್ಯಾಯೇತ್ ಯಂ ಇತಿ ಷೋಡಶವಾರೋಚ್ಚಾರಿತ ವಾಯು ಬೀಜೇನ ಪಿಂಗಲಯಾ ಪೂರಕೇಣ ತಂ ಪಾಪಪುರುಷಂ ಶೋಷಯಿತ್ವಾ ಕುಂಭಕೇ ರಂ ಇತಿ ಚತುಷ್ಷಷ್ಟಿ ವಾರೋಚ್ಚಾರಿತವನ್ನಿಬೀಜೇನ ತಂದಗ್ಧ್ವಾ ಪುನಃ ಯಂ ಇತಿ ದ್ವಾತ್ರಿಂಶದ್ವಾರೋಚ್ಚಾರಿತ ವಾಯು ಬೀಜೇನ ತದ್ಭಸ್ಮ ಈಡಯಾ ರೇಚಯೇತ್ ಔಂ ಭೂರ್ಭುವಃಸ್ವಃ ತತ್ಸವಿತುರ್ವರೇಣ್ಯಂ ಭರ್ಗೋ ದೇವಸ್ಯ ಧೀಮಹಿ ಧಿಯೋ ಯೋ ನಃ ಪ್ರಚೋದಯಾತ್ ಓಂ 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 ಔಂ ಹಂಸಃ ಔಂ ಹಂಸಃ ಔಂ ಹಂಸಃ ಔಂ ಹಂಸಃ ಯಂ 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 ರಂ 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 ಯಂ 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 ಬ್ರಹ್ಮರಂಧ್ರಗತೆ ಚಂದ್ರಮಂಡಲೇ ಮೃತವರ್ಷಿಣೀ ಭವಾನೀ ಭೂಮಿಶುದ್ಧ್ಯರ್ಥಂ ಭಾವಯೇದ ಮೃತೇಶ್ವರೀಂ
ततस्तन्मौलिनिःसन्दसुधाकल्लोलवृष्टिभिः चिन्तयेन् मनसात्मानं भूमिशुद्धिरियं भवेत् इति संक्षेपतो भूशुद्धिः अथ भूतशुद्धिः इडया वायुमापूर्यकुम्भके लं वं रं यं हम् इति पञ्चभूतबीजानि सकृतावर्त्यस्पिङ्गलया रेचयेत् ततो अमित्यमृतबीजेन प्राणायामं कृत्वा सद्वासनात्मकं देवी शरीरमुत्पाद्य सोऽहम् इति मन्त्रेण कुण्डलिनीं ब्रह्मणो वरुत्य तत्र स्थैञ्जीवं हृदि निधाय कुण्डलिनीं मूलाधारगतां विभावयेत् इति संक्षेपतो भूतशुद्धिः लं वं रं यं हं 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 वं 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 सोऽहम् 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 ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्छे ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्छे ॐ ॐ ॐ ॐ ॐ ॐ अथ प्राणप्रतिष्ठा हृदि हस्तं दत्वा ॐ मां ह्रीं क्रों मम प्राणा इह प्राणाः ॐ मां ह्रीं क्रों मम जीव इह स्थितः ॐ आं ह्रीं क्रों मम सर्वेन्द्रियाणि ॐ आं ह्रीं क्रों मम वाङ्मनस्त्वक्चक्षुः श्रोत्रजिह्वाघ्राणप्राणा इहागत्य सुखैञ्चिरं तिष्ठन्तु नमः मम गर्भाधानादिपञ्चदश संस्कारसिद्ध्यर्थं पञ्चदश प्रणवावृत्तिः कर्षे ॐ ॐ ॐ ॐ
ओम। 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 रक्ताम्बोधिस्तपोतुल्लसदृढसरोजादिरूढाकराब्जैः पाशङ्कोदण्डमीक्षूद्भवमथ गुणमप्यङ्कुशं पैञ्चबाणान् बिभ्राणाश्रुक्कपालं त्रिनयनलसिता पीनमक्षूर्वहाड्या देवी बालार्कवर्णा भवतु सुखकरी प्राणशक्तिः परान्नः सुप्रतिष्ठितमस्त्विति संक्षेपेण प्राणप्रतिष्ठा अथ मातृकान्यासो यथ पैञ्जलिं बद्ध्वा ओम अम आम ईम ईम ओम ओम रूम रूम लूम लूम एम ऐम ओम ओम अम अह ओम कं खं गं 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 चं छं जं झं यं टं ठं डं ढं नं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं षं सं हं ळं क्षं ओम अम आम ईम ईम ओम ओम रूम रूम लूम लूम एम ऐम ओम ओम अम अह ओम कं खं गं गं घं चं छं जं झं यं टं ठं डं ढं नं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं षं सं हं ळं क्षं ओम अम आम ईम ईम ओम ओम रूम रूम लूम लूम एम ऐम ओम ओम अम अह ओम कं खं गं गं घं चं छं जं झं यं टं ठं डं ढं नं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं षं सं हं ळं क्षं ओम अम कं खं गं घं गं आम अंगुष्ठाभ्यां नमः ओम इं चं छं जं झं यं ईं तर्जनीभ्यां नमः ओम
उम टम ठम डम ढम णम ओम मध्यमाभ्यां नमः औं ऐं तम थम दम धम नम ऐं अनामिकाभ्यां नमः औं ओं पं फं बं भं मं औं कनिष्ठिकाभ्यां नमः औं अं यं रं लं वं शं षं सं हं अः करतलकरपृष्ठाभ्यां नमः औं अम आम ईम ईम ओम ओम रूम रूम लूम लूम एम ऐम ओम औम अम अह औम कं खं गं गं घं चं छं जं जं यं औम टं ठं डं ढं णं तं थं दं धं नं पं फं औम बं भं मं यं रं लं औम वं शं षं सं औम हं क्षं इति मातृका बीजान्यञ्जलिगतानि विभाव्य मूर्धादिपादान्तैन्त्रीरन्यसेदिति संक्षेपः इति मातृकान्यासः ततो मूलेनाचम्य प्राणानायामयेत् ॐ ॐ ॐ ॐ ॐ ॐ ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे अथ दीपस्थापनम् कृतदीपो भवेत् दक्षे तैलदीपस्तु वामतः सितवर्तियुतो दक्षे रक्तवर्तिस्तु वामतः देव्या इति शेषः तत्स्थापनप्रकारः देवीपीठदक्षिणतो भूमौ गन्धेन त्रिकोणौ विलिख्य दीपाधारयन्त्राय नमः इति गन्धपुष्पाक्षतैः समर्च तत्र घृतपूर्णौ शुक्लवर्तियुतं दीपपात्रं संस्थाप्य दीपं प्रज्वाल्यनाम्ना पञ्चोपचारैः सम्पूज्य भो दीपदेवी रूपस्त्वं कर्मसाक्षीय विघ्नकृत् यावत्कर्मसमाप्तिः स्यात् तावत्त्वं सुस्थिरो भव इति सम्प्रार्थ्य तेनैव प्रकारेण देवी पीठवामभागे प्राग्वरत्रिकोणे तैलपूर्णौ रक्तवर्तियुतं दीपपात्रं संस्थाप्य दीपं प्रज्वाल्य सम्पूज्य भोदीपदेवी रूपस्त्वं कर्मसाक्षीय विघ्नकृत् यावत्कर्मसमाप्तिः स्यात् तावत्त्वं सुस्थिरो भव इति मन्त्रेण प्रार्थयामि एतौ स्थापितदीपावासमाप्तिरक्षेत् अथ यन्त्रे देवतास्थापनं दीपद्वयमध्यपीठे ताम्राद्यन्यतमपत्रे भूर्जपत्रे वा कुङ्कुमादिना दिव्यष्टगन्धेन वा वैकृतिकरहस्योक्तं यन्त्रं लिखेत् ॐ ऐं महाकाल्यै नमः ॐ महाकालीम् आवाहयामि ॐ ह्रीं महालक्ष्म्यै नमः ॐ महालक्ष्मीम् आवाहयामि ॐ क्लीं महासरस्वत्यै नमः ॐ महासरस्वतीम् आवाहयामि ॐ स्वरया सह विरिञ्चये नमः ॐ सरस्वतीब्रह्माणि आवाहयामि ॐ गौर्या सह रुद्राय नमः ॐ गौरीरुद्रौ आवाहयामि ॐ लक्ष्म्या सह ऋषिकेशाय नमः ॐ लक्ष्मीऋषिकेशौ आवाहयामि ॐ अष्टादशभुजायै नमः ॐ अष्टादशभुजाम् आवाहयामि ॐ दशाननायै नमः ॐ दशाननाम् आवाहयामि ॐ अष्टभुजायै नमः ॐ अष्टभुजाम् आवाहयामि ॐ महिषाय नमः ॐ सिंहाय नमः ॐ कालाय नमः ॐ मृत्यवे नमः
ओम अस्य श्रीनवारणमन्त्रस्य ब्रह्म विष्णुमहेश्वरा ऋषयः गायत्र्युष्णिगनुष्टुवश्छन्दांसि श्रीमहाकाली महालक्ष्मी महासरस्वती स्वरूपिणी तुळजा भवानी देवताः नन्दाशाकम्भरी भीमाः शक्तयः रक्तदन्तिका दुर्गा भ्रामर्यो बीजानि अग्निवायुसूर्यास्तत्त्वानि श्रीजगदम्बा प्रीत्यर्थे न्यासे पूजायाञ्च इञ्च विनियोगः ऋषादिन्यासान् ॐ ऐं ह्लीं क्लीं चामुण्डायै विच्चे मूलषडङ्गन्यासांश्च विधाय कलशशङ्खघण्टाः सम्पूज्य ॐ हृदयाय नमः ॐ शिरसे नमः ॐ शिखायै नमः ॐ कवचाय नमः ॐ नेत्रत्रयाय नमः ॐ अस्त्राय नमः अपवित्रः पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यः स्मरेत् पुण्डरीकाक्षं स बाह्याभ्यन्तरं शुचिः ॐ ऐं ह्लीं क्लीं चामुण्डायै विच्चे मूलेनात्मानं पूजाद्रव्याणि च प्रोक्षेत् विस्तरभयादर्घ्यस्थापननेह लिख्यते अथ सरस्वती पूजनम् ॐ नमः पिशाचनिकरङ्किनी त्रिशूलखड्गहस्ते सिंहारूढे एह्येहि आगच्छ आगच्छ इमां पूजां गृण्ण गृण्ण नमः श्रीसप्तशतीसरस्वत्यै नम आवाहयामि तत् ॐ ह्लीं चण्डिकायै नमः इति मन्त्रेण पञ्चोपचारैः पूजयेत् अथ शापोद्धारमन्त्रः ॐ ह्लीं क्लीं श्रीं क्रां क्रीं चण्डिके देवीः शापानुग्रहं कुरु कुरु नमः ॐ ह्लीं क्लीं श्रीं क्रां क्रीं चण्डिके देवीः शापानुग्रहं कुरु कुरु नमः ॐ ह्लीं क्लीं श्रीं क्रां क्रीं चण्डिके देवीः शापानुग्रहं कुरु कुरु नमः ॐ ह्लीं क्लीं श्रीं क्रां क्रीं चण्डिके देवीः शापानुग्रहं कुरु कुरु नमः ॐ ह्लीं क्लीं श्रीं क्रां क्रीं चण्डिके देवीः शापानुग्रहं कुरु कुरु नमः ॐ ह्लीं क्लीं श्रीं क्रां क्रीं चण्डिके देवीः शापानुग्रहं कुरु कुरु नमः ॐ ह्लीं क्लीं श्रीं क्रां क्रीं चण्डिके देवीः शापानुग्रहं कुरु कुरु नमः अथ उत्कीलनमन्त्रः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं ह्लीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः अथ चण्डी कवचम् ॐ श्री गणेशाय नमः ॐ श्री सरस्वत्यै नमः ॐ श्री गुरुभ्यो नमः ॐ श्री कुलदेवतायै नमः अविघ्नम् अस्तु ॐ नारायणाय नमः ॐ नरायणरोत्तमाय नमः ॐ सरस्वतीदेव्यै नमः ॐ वेदव्यासाय नमः अस्य श्रीचण्डी कवचस्य ब्रह्मा ऋषिः अनुष्टुप् छन्दः चामुण्डा देवता अङ्गन्यासोक्तमातरो बीजं दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तशती पाठांग जपे विनियोगः ॐ नमश्चण्डिकायै ॐ मार्कण्डेय उवाच
ओं यद्गुह्यं परमल्लोके सर्वरक्षाकृन्नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमो विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने। प्रथमौ शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पञ्चमौ स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रिश्च महागौरीति चाष्टमं नवमौ सिद्धिदात्री च नवदुर्गा प्रकीर्तिताः। उक्तानि तानि नामानि ब्रह्मणैव महात्मना। अग्निना दह्यमानस्तु शत्रुमध्ये गतो रणे विषमे दुर्गमे चैव भयार्ताः शरणङ्गताः। न तेषां जायते किञ्चिदशुभं रणसङ्कटे नापतन् तस्य पश्यामि शोकदुःखभयन्नहि। यैस्तु भक्त्या स्मृता नूनं तेषां सिद्धिः प्रजायते। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्रीगजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता नानाभरणशोभाढ्या नानारत्नोपशोभिताः। दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुलाः शङ्खञ्चक्रं गदां शक्तिं हलैञ्च मुसलायुधं खेटकं तोमरैञ्चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलैञ्च शार्ङ्गमायुधमुत्तमं कुलिशं परिघं खड्गं पट्टिशं मुद्गरं तथा दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानीत्थं देवानाञ्च हिताय वै। महाबले महोत्साहे महाभयविनाशिनि त्राहिमान् देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनि। प्राच्यां रक्षतु मामैन्द्री अग्नेय्यामग्निदेवता दक्षिणेव तु वाराही नैऋत्यां खड्गधारिणी। प्रतीच्यां वारुणी रक्षेद्वायव्यां मृगवाहिनी उदीच्यां रक्षकौबेरिः ईशान्यां शूलधारिणी। ऊर्ध्वं ब्रह्माणी मे रक्षेदस्ताद्वैष्णवी तथा एवं दशदिशो रक्षेच्चामुण्डा शववाहना। जया मे अग्रतस्थातु विजयास्थातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता। शिखां मे द्योतिनी रक्षेदुमा मूर्ध्नि व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षेद्यशस्विनी। त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी। कपोलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी। नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायाञ्च सरस्वती। दन्तान् रक्षतु कौमारी कण्ठमध्ये तु चण्डिका। घण्टिकायां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेद्वाचं मे सर्वमङ्गला। ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः कण्ठे नलिकान्नलकूबरी। खड्गधारिण्युभौ स्कन्दौ बाहू मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेदम्बिका चाङ्गुलीस्तथा। नखाञ्चूलेश्वरी रक्षेत् कुक्षौ रक्षेन्नलेश्वरी स्तनौ रक्षेन्महालक्ष्मीर्मनः शोकविनाशिनी। हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेद्गुह्यङ्गुह्येश्वरी तथा कट्यां भगवती रक्षेज्जानुनी विन्यवासिनी। भूतनाथा च मेढ्र मे ऊरु महिषवाहिनी जंघे महाबला प्रोक्ता सर्वकामप्रदायिनी। गुल्फयोर्नारसिंही च पादौ चामित तेजसी पादांगुली श्रीर्मे रक्षेत् पादाधस्तलवासिनी। नखान्दंष्ट्राः कराली च केशांश्चैवोर्ध्वकेशिनी। रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसामांसान्यस्ति मे दांसि पार्वती। अन्तराणि कालरात्रिश्च पित्तैञ्च मुकुटेश्वरी। पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी स्नसा जालमभेद्या सर्वसन्धिषु। शुक्रं ब्रह्माणि मे रक्षेच्छायां छत्रेश्वरी तथा अहंकारं मनोबुद्धिं रक्ष मे धर्मचारिणी। प्राणापानौ तथा व्यानौ समानौ दानमेव च। यशः कीर्तिं च लक्ष्मीं च सदा रक्षतु वैष्णवी। गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्षचण्डिके। पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी। मार्गं क्षेमकरी रक्षेद्विजया सर्वतः स्थिता।
धनेश्वरी धनौ रक्षेत् कुमारी कन्यकास्तथा मार्गं क्षेमकरी रक्षेत् विजया सर्वतः स्थिता रक्षाहीनं तु यस्थानौ वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवि जयन्ती पापनाशिनी देव्यास्तु कवचेनानेनाद्रक्षितः तनुः पुमान् पदमेकं न गच्छेत्तु यदिच्छेच्छुभमात्मनः कवचेनावृतो नित्यं यत्र यत्रादिगच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः यं कामयते कामन्तं प्राप्नोति निश्चितं परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेषु पराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभम् यः पठेत् प्रतितो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवीकला भवेत्तस्य त्रैलोक्येष्वपराजितः जीवेद्वर्षशतं सागरमपुमृत्युविवर्जितः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरैञ्जङ्गमं वापि कृत्रिमैञ्चापि यद्वशम् आभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः केचराश्चैव जलजाश्चोपदेशिकाः सहजाः कुलजामाला शाकिनी डाकिनी तथा अंतरिक्षचरा घोरा डाकिन्यश्च महाबलाः ग्रहभूत पिशाचाश्च यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेतालाः कूष्माण्डा भैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेद्राज्ञस्तेजो वृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा निर्विघ्नेन भवेत् सिद्धिश्चण्डी जपसमुद्भवा यावद्भूमण्डलं दत्ते सशैलवनकाननं तावत् तिष्ठति मेदिन्यां सन्तति पुत्रपौत्रिकी देहान्ते यत्सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः वाराहपुराणे हरिहर ब्रह्म विरचितं देव्याः कवचम् अथार्गलास्तोत्रम् ओम् अस्य श्री अर्गलास्तोत्रमन्त्रस्य विष्णुर्ऋषिः अनुष्टुप् छन्दः श्रीमहालक्ष्मीर्देवता श्रीजगदम्बा प्रीतये सप्तशती पाठाङ्गजपे विनियोगः ॐ नमश्चण्डिकायै जयन्ती मङ्गलाकाली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वदा नमोऽस्तु ते मधुकैटवविद्रावी विधातृवरदे नमः रूपं देहि जयं देहि यशो देहि द्वशो जहि महिषासुरनिर्नाश विधात् त्रिवरदे नमः रूपं देहि जयं देहि यशो देहि द्वशो जहि वन्दिताङ्घ्रियुगे देवि सर्वसौभाग्यदायिनी रूपं देहि जयं देहि यशो देहि द्वशो जहि रक्तबीजवधे देवि चण्डमुण्डविनाशिनी रूपं देहि जयं देहि यशो देहि द्वशो जहि शुम्भस्य च निशुम्भस्य धूम्राक्षस्य च मर्दिनी रूपं देहि जयं देहि यशो देहि द्वशो जहि देवी प्रचण्ड दोर्दण्ड दैत्यदर्पविनाशिनी रूपं देहि जयं देहि यशो देहि द्वशो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि यशो देहि द्वशो जहि नतेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि यशो देहि द्वशो जहि स्तुवद्भ्यो भक्तिपूर्वं त्वायि चण्डिके व्याधिनाशिनि रूपं देहि जयं देहि यशो देहि द्वशो जहि चण्डिके सततं ये त्वामर्चयन्तीह भक्तितः रूपं देहि जयं देहि यशो देहि द्वशो जहि देहि सौभाग्यमारोग्यं देहि देवि परं सुखं रूपं देहि जयं देहि यशो देहि द्वशो जहि विदेहि द्विषतान्नाशं विदेहि बलमुच्चकैः रूपं देहि जयं देहि यशो देहि द्वशो जहि विदेहि देविस्कल्याणं विदेहि परमाश्रियं रूपं देहि जयं देहि यशो देहि द्वशो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि द्वशो जहि प्रचण्डदैत्यदर्पघ्ने चण्डिके प्रणताय मे रूपं देहि जयं देहि यशो देहि द्वशो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरि रूपं देहि जयं देहि यशो देहि
द्विषोजहि कृष्णेन संस्तुते देवि शश्वद्भक्त्या त्वमम्बिके रूपं देहि जयन्देहि यशोदेहि द्विषोजहि हिमाचलसुतानाथ संस्तुते परमेश्वरि रूपं देहि जयन्देहि यशोदेहि द्विषोजहि सुरासुरशिरोरत्न निगृष्टचरणेऽम्बिके रूपं देहि जयन्देहि यशोदेहि द्विषोजहि इन्द्राणीपतिसद्भाव पूजिते परमेश्वरि रूपं देहि जयन्देहि यशोदेहि द्विषोजहि देवि भक्तजनोद्दाम दत्तानन्दोदयेऽम्बिके रूपं देहि जयन्देहि यशोदेहि द्विषोजहि पुत्रान् देहि धनन्देहि सर्वकामांश्च देहि मे रूपं देहि जयन्देहि यशोदेहि द्विषोजहि पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसारसागरस्य कुलोद्भवाम् इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः स तु सप्तशतीसङ्ख्या वरमाप्नोति सम्पदां मार्कण्डेयपुराणे अर्गलास्तोत्रम् अथ कीलकम् ॐ अस्य श्रीकीलकस्तोत्रमन्त्रस्य शिवऋषिः अनुष्टुप् छन्दः श्रीमहासरस्वतीदेवता श्रीजगदम्बा प्रीत्यर्थं सप्तशती पाठाङ्गजपे विनियोगः ॐ नमश्चण्डिकायै ॐ मार्कण्डेयुवाच विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमार्गधारिणे सर्वमेतद्विनायस्तु मन्त्राणामपि कीलकं सोऽपि क्षेमं ममाप्नोति सततं जाप्य तत्परः सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतान्नित्यं स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्ध्यन्ति लोकशङ्कामिमांहरः कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम् स्तोत्रं वै चण्डिकायास्तु तच्च गुह्यञ्चकारसः समाप्तिर्न च पुण्यस्य तां यथावन्नियन्त्रणां समाप्नोति सुपुण्येन तां यथावन्नियन्त्रणां सोऽपि क्षेममवाप्नोति सर्वमेव न संशयः कृष्णायां वा चतुर्दश्यामष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितम् निष्किलं च ततः कृत्वा पठितव्यं समाहितैः यो निष्कीलां विधायै नान्नित्यं जपति सुस्फुटं स सिद्धः सगणस्योऽपि गन्धर्वो जायते वने न चैवापिटतस्तस्य भयं क्वापि जायते नापमृत्युवशं याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत ह्य कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नमिदं प्रारभ्यते बुधैः सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानिः परो मोक्षः स्तूयते सानकिञ्जनैः सप्तशत्या जपात् पूर्वं पठेत् कीलकमुत्तमं हृद्यं काममवाप्नोति हृदि देवी सदा वसेत् भगवत्याः कीलकस्तोत्रम् ॐ अस्य श्रीनवारणमन्त्रस्य ब्रह्मविष्णुरुद्रारुषयः गायत्र्युष्णिगनुष्टुवश्छन्दांसि श्रीमहाकाली महालक्ष्मी महासरस्वती तुळजा भवानी देवताः नन्दा शाकम्भरी भीमा शक्तयः रक्तदन्तिका दुर्गा भ्रामर्यो बीजान्यग्निवायुः सूर्यास्तत्त्वानि श्रीमहाकाली महालक्ष्मी महासरस्वती तुळजा भवानी प्रीत्यर्थं जपे विनियोगः ब्रह्मविष्णुरुद्रऋषिभ्यो नमः शिरसि गायत्र्युष्णिगनुष्टुभ्यो नमो मुखे श्रीमहाकाली महालक्ष्मी महासरस्वती तुळजा भवानी देवताभ्यो नमः हृदि नन्दा शाकम्भरी भीमा शक्तिभ्यो नमो दक्षिणस्तने रक्तदन्तिका दुर्गा भ्रामरी बीजेभ्यो नमो वामस्तने अग्निवायुसूर्यतत्त्वेभ्यो नमो नाभौ ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे अथ मूलषडङ्गन्यासः ॐ ऐं अङ्गुष्ठाभ्यां नमः ॐ म्रीं तर्जनीभ्यां नमः ॐ क्लीं मध्यमाभ्यां नमः ॐ चामुण्डायै अनामिकाभ्यां नमः ॐ विच्चे कनिष्ठिकाभ्यां नमः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे करतलकरपृष्ठाभ्यां नमः एवं हृदयादि
ఔం ఐం ఔం ఐం హ్లీం క్లీం చాముండాయై విచ్చేహృదయాయ నమః ఔం హ్లీం ఔం ఐం హ్లీం క్లీం చాముండాయై విచ్చే శిరసే నమః ఔం క్లీం ఔం ఐం హ్లీం క్లీం చాముండాయై విచ్చే శిఖాయై నమః ఔం చాముండాయై ఔం ఐం హ్లీం క్లీం చాముండాయై విచ్చే కవచాయ నమః ఔం విచ్చే ఔం ఐం హ్లీం క్లీం చాముండాయై విచ్చే నేత్రాభ్యాం నమః ఔం ఐం హ్లీం క్లీం చాముండాయై ఔం ఐ మ్లీం క్లీం చాముండాయై విచ్చే అస్త్రాయ నమః తదోక్షర న్యాసః ఔ మ్లీం అం నమః శిరసి ఔ మ్లీం ఆం నమః లలాటే ఔం ఐం నమః శిఖాయాం ఔ మ్లీం నమో దక్షిణనేత్రే ఔం క్లీం నమో వామనేత్రే ఔం చాం నమో దక్షిణకర్ణే ఔం ముం నమో వామకర్ణే ఔం డాం నమో దక్షిణనాసాయాం ఔం యైం నమో వామనాసాయాం ఔం విం నమో ముఖే ఔం చిన్ నమో గుయ్యే ఏవం విన్యస్యాష్టవారం మూలేన వ్యాపకం కుర్యాత్ ఔం ఐం హ్లీం క్లీం చాముండాయై విచ్చే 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 అథాంగన్యాసః ఔం ఐం ప్రాచ్యై నమః ఔం ఐం అగ్నేయై నమః ఔం మ్లీం దక్షిణాయై నమః ఔం మ్లీం నైరుత్యై నమః ఔం క్లీం ప్రతీచ్యై నమః ఔం క్లీం వాయవ్యై నమః ఔం చాముండాయై ఉదీచ్యై నమః ఔం చాముండాయై ఈశాన్యై నమః ఔం ఐం మ్లీం క్లీం చాముండాయై విచ్చే ఊర్ధ్వాయై నమః ఔం ఐం మ్లీం క్లీం చాముండాయై విచ్చే భూమ్యై నమః అథ ధ్యానం ఖడ్గైం చక్రగదేషు చాప పరిగాయం చూలంబుషుండిం శిరః శంఖం సన్నతీంకరైస్త్రినయనాం సర్వాంగభూషావృతాం నీలాశ్మద్యుతిమాస్య పాదశకాం సేవే మహాకాళికాయ యామస్తౌత్స్వపితే హరౌ కమలజో హంతుం మధుంకైటవం అక్షస్రక్పరశూగదేషు కులిశం పద్మంధనుః కుండికాం దండం శక్తిమసీం చ చర్మజలజం ఘంటాం సురాభాజనం శూలం పాశసుదర్శనే చ దదతీం హస్తైః ప్రవాళప్రభాం సేవే సైరివ మర్దినీమిహ మహా లక్ష్మీం సరోజస్థితాం ఘంటాశూలహలా నిశంఖముసలే చక్రంధనుః సాయకం హస్తాబ్జైర్దదతీం ఘనాంతవిలసచ్చీతాంశుతుల్యప్రభాం గౌరీదేహ సముద్భవాన్ త్రిజగతామాధారభూతాం మహా పూర్వామత్ర సరస్వతీమనుభజే చుంభాదిదైత్యార్దినీం మానసోపచారైః సంపూజ్య ఔం తుళజాభవాన్యై నమః గంధం పరికల్పయామి పుష్పం పరికల్పయామి ధూపం పరికల్పయామి దీపం పరికల్పయామి నైవేద్యం పరికల్పయామి ఔం మాం మాయే మహామాలే సర్వశక్తిస్వరూపిణి చతుర్వర్గస్త్వయి న్యస్తస్తస్మాన్ మాం సిద్ధిరాభవ ఇతి మాలాం ప్రార్థ్య ఔం మ్లీం సిద్ధ్యై నమః ఇతి మాలాం నత్వా జపేత్ మంత్రార్థస్తు మహాసరస్వత్యాది రూపే చిత్ సదానందమయే చండికే త్వాం బ్రహ్మ విద్యా ప్రాప్త్యర్థం వయం సర్వదా ధ్యాయామః ఇత్యర్థానుసంధాన పూర్వకం నవారణ మంత్రం అష్టోత్తరశతవారైం జప్త్వా షడంగన్యాసం కృత్వా రాత్రిసు తంజపేత్ తద్వైదికం పౌరాణం వా తత్రేదం వైదికం రాత్రీతి సుక్తస్య ఉషిక ఋషి రాత్రిర్దేవతా గాయత్రిఛందః శ్రీజగదంబా ప్రీత్యర్థే సప్తశతీ పాఠాదౌ జపే వినియోగః ఔం ఐం హ్లీం క్లీం చాముండాయై విచ్చే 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 ఔం ఐం హ్లీం క్లీం చాముండా
चामुंडायै विच्चे ॐ ऐं ह्रीं क्लीं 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 चामुंडायै विच्चे
ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे। अथ पौराणं विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभुः ब्रह्मवाच त्वं स्वाहा त्वं स्वधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्यायानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननीपरा त्वयेतद्धार्यते विश्वं त्वयेतत्सृज्यते जगत् त्वयेतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा सृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संवृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महेश्वरी प्रकृतिस्त्वञ्च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रलीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिगायधा सौम्या सौम्यतरा शेष सौम्येभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्या शक्तिः सा त्वं किं स्तूयते मया यया त्वया जगत्स्रष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावशन्नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णोः शरीरग्रहणमहमीशा नैव च कारितास्ते यतोतस्त्वां कस्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वैरुदारैर्देवि संस्तुतां मोहयैतौ दुराधर्षावसुरौ मधुकैटभौ प्रबोधयञ्च जगत्स्वामी नियतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ओं श्री सप्तशती स्तोत्रमाला मंत्रस्य ब्रह्म विष्णुरुद्रारुषयः गायत्रुष्णिगणुष्टुवश्छन्दांसी श्री महाकाली महालक्ष्मी महासरस्वती तुलजा भवानी देवताः नन्दाशाकम्भरी भीमा शक्तयः रक्तदन्तिका दुर्गा भ्रामर्यो बीजानि अग्निवायुः सूर्यास्तत्त्वानि ऋग्यजुः सामवेदा ध्यानानि मम सकलकामना सिद्धये श्रीमहाकाली महालक्ष्मी महासरस्वती तुलजा भवानी प्रीत्यर्थे जपे विनियोगः तत्रादौ न्यासः ॐ खड्गिनी शूलिनी घोरागदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिगायुधा अङ्गुष्ठाभ्यां नमः हृदयाय नमः ओं शूलेन पाहिनो देवी पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्जाने स्वनेन च तर्जनीभ्यां नमः शिरसे नमः ओं प्राच्यां रक्षप्रतीच्यायञ्च चण्डिके रक्षदक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तथेश्वरी मध्यमाभ्यां नमः शिखायै नमः ओं सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराणि तैरक्षास्मांस्तथा भुवम् अनामिकाभ्यां नमः कवचाय नमः ॐ खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः कनिष्ठिकाभ्यां नमः नेत्राभ्यां नमः ॐ सर्वस्वरूपे सर्वेशे सर्वशक्तिः समन्विते भयेभ्यस्त्राहिनो देवि दुर्गे देवि नमोऽस्तु ते करतलकरपृष्ठाभ्यां नमः अस्त्राय नमः एवं हृदयादि ॐ अथ चण्डी पञ्चाक्षरमन्त्रन्यासः ॐ ह्रीं हृदयाय नमः ॐ चं शिरसे नमः ॐ डिं शिखायै नमः ॐ कां कवचाय नमः ॐ यैं नेत्रत्रयाय नमः ॐ ह्रीं चण्डिकायै अस्त्राय नमः अथ चक्रन्यासः ॐ शम्भुतेजोज्ज्वलज्वालामालिनी पावके ह्रलां नन्दायै अङ्गुष्ठाभ्यां नमः हृदयाय नमः ॐ शम्भुतेजोज्ज्वलज्वालामालिनी पावके ह्रलीं रक्तदन्तिकायै तर्जनीभ्यां नमः शिरसे नमः
ओम शंभु तेजो ज्वल ज्वाला मालिनी पावके रूम शाकंभर्यै मध्यमाभ्यां नमः शिखायै नमः। ओम शंभु तेजो ज्वल ज्वाला मालिनी पावके रलै दुर्गायै अनामिकाभ्यां नमः कवचाय नमः। ओम शंभु तेजो ज्वल ज्वाला मालिनी पावके रलौ भीमायै कनिष्ठिकाभ्यां नमः नेत्रत्रयाय नमः। ओम शंभु तेजो ज्वल ज्वाला मालिनी पावके रलः भ्रामर्यै करतलकरपृष्ठाभ्यां नमः शस्त्राय नमः। अथ ध्यानम्। विद्युद्दाम समप्रभा मृगपति स्कंदस्थिता भीषणां कन्याभिः करवाल खेट विलसद्धस्ताभिरा सेविताम् हस्तैश्चक्रधरासि खेट विशिकांश्चापङ्गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। इति ध्यात्वा मनसा सम्पूज्य गुरुदेवतात्मैक्यां विभाव्यार्थानुसन्धानपूर्वकं मध्यमस्वरेण चण्डीस्तवं पठेत्। अथ सप्तशती प्रथमचरितम्। प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम् श्रीमहाकाली प्रीत्यर्थं धर्मार्थं जपे विनियोगः खड्गैश्चक्रगदेषु चापपरिघान् शूलम्बुशुण्डिविशिरः शङ्खं सन्दधतीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौत्सुपिते हरौ कमलजो हन्तुं मधुङ्कैटभम्। ओं नमश्चण्डिकायै। ओं ऐं मार्कण्डेय उवाच सावर्णे सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद् गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागस्सावर्णिस्तनयो रवेः स्वारोचिषेऽन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजा भुत्समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्रानि वौरसान् बभूवुः शत्रवो भूपाः कोला विध्वंसिनस्तदा तस्य तैरभवद्युद्धमति प्रबलदण्डिनः न्यूनैरपि स तैर्युद्धे कोला विध्वंसिभिरजतः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलैञ्चापरुतं तत्रापि स्वपुरै ततः ततो मृगया व्याजेन ऋतस्वाम्यः स भूपतिः एकाकी हयमारुह्य जगाम गहनौवनं स तत्राश्रममद्राक्षी द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितं तस्थौ कैञ्चित् सकालैञ्च मुनिना तेन सत्कृतः इतश्चेतश्च विचरंस् तस्मिन् मुनिवराश्रमे सोचिन्तयत्तदा तत्र ममत्वाकृष्टमानसः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्वृत्तैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरो हस्ती सदा मदः मम वैरिव संयातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवन्तेऽद्य कुर्वन्त्यन्यमहीभृताम् असम्यग्व्यशीलैस्तैः कुर्वद्भिः सततव्ययं सञ्चितस्सोऽतिदुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकन्ददर्शसः सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र कः सशोक इव कस्मात्त्वं दुर्मना इव लक्ष्यसे इत्याकरणे वचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच स तं वैश्य प्रश्रयावनतो नृपं। वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनाङ्कुले पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनं वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकां प्रवृत्तिं स्वजनानाञ्च दाराणाञ्चात्र संस्थितः किन्नु तेषां गृहे क्षेममक्षेमं किन्नु साम्प्रतम्
कथन्ते किन्नु सद्वृत्ता दुर्वृत्ता किन्नु मे सुताः। राजुवाच यैर्निरस्तो भवान् लुब्धैः पुत्रदारादिभिरधनैः तेषु किं भवतः स्नेहमनुबध्नाति मानसं। वैश्यवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः। यैः संत्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दैञ्च हार्दितेष्वेव मे मनः। किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवणैञ्चित्तं विगुणैष्वभिबन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यैञ्च जायते। करोमि किं यन्न मनस्तेष्व प्रीतिषु निष्ठुरं। मार्कण्डेयवाच ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः कृत्वा तु तौ यथा न्यायं यथार्हन्तेन संविदम् उपविष्टौ कथाः काश्चिच्चक्रतुर्वैश्यपार्थिवौ। राजोवाच भगवंस्त्वामहं प्रष्टुमिच्छामेकं वदस्व तत् दुःखाय यन्मे मनसः स्वच्चित्ता यत्ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयञ्च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्झितः स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यति एवमेष तथा हैञ्च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये ममत्वाकृष्टमानसौ। तत्किमेतन्महाभागयन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकान्धस्य मूढता। ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयाश्च महाभाग यान्ति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचिद्रात्रावन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः। ज्ञानिनो मनुजाः सत्यं किन्नु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः। ज्ञानैञ्च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणाञ्च यत्तेषां तुल्यमन्यत्तथोभयोः। ज्ञानेऽपि सति पश्यैतान् पतङ्गाञ्छावचञ्चुषु कणमोक्षाद्रुतान्मोहात् पीड्यमानानपि क्षुधा। मानुषा मनुजव्याघ्रसाभिलाषाः सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किन्न पश्यसि। तथापि ममता वर्ते मोहगर्ते निपातिताः महामायाप्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः महामाया हरेश्चैषा तया सम्मूयते जगत्। ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्यमोहाय महामाया प्रयच्छति। तया विसृज्यते विश्वं जगदे तच्चराचरम् सैषा प्रसन्ना वरदा नृणां भवति मुक्ते। सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी। राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज। यत्प्रभावाच सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदां वर। ऋषिर्वाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम। देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते। योगनिद्रां यदा विष्णुर्जगत्ये कारणवीकृते आस्तीर्यशेषमभजत् कल्पान्ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माणमुद्यतौ। सनाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तैञ्च जनार्दनं तुष्टावयोगनिद्रान्तामेकाग्रहृदयस्थितः विबोधनार्थाय हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसः प्रभुः। ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि षट्कारस्वरात्मिका सुधात्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैतद्धारिते विश्वं त्वयैतत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा।
विसृष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संवृतिरूपान्ते जगतोस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महेश्वरी प्रकृतिस्त्वयि च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रलीस्त्वं बुद्धिर्बोधलक्षणा लज्जापुष्टिस्तथा तुष्टिस्त्वं शान्तिः क्षान्तिरेव च खड्गिनी शूलिनी घोरागदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणभुषुण्डी परिघायुधा सौम्या सौम्यतरा शीर्षसौम्येभ्यस्त्वतिसुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिद्वस्तु सदसद्वाखिलात्मिके तस्य सर्वस्याशक्तिः सा त्वं किं स्तूयसे मया यया त्वया जगत्स्रष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावशन्नीतः कस्त्वां स्तोतुमिहेश्वरः विष्णोः शरीरग्रहणमहमीशानेव च कारितास्ते यतोतस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वैरुदारैर्देवि संस्तुता मोहयैतौ दुराधर्षा वसुरौ मधुकैटभौ प्रबोधयं च जगत्स्वामी नियतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ऋषिर्वाच एवं स्तुता तदा देवी तामसी तत्र वेधसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहू हृदयेभ्यस्तथो रसः निर्गम्य दर्शनी तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवैः शयनात् ततः सददृशै च तौ मधुकैटभौ दुरात्मानावतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावत्तुं ब्रह्माणैञ्जनितोद्यमौ समुत्थाय तदस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणौ विभुः तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरुस्मत्तो प्रियतामिति केशवम् श्रीभगवानुवाच भवेता मध्य मे तुष्टौ मम वध्यावुभावपि किमन्येन वरेणात्र एतावद्धिवृतं मया ऋषिर्वाच वञ्चिताभ्यामिति तदा सर्वमापो मयैं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवाञ्जहिनयत्रोर्वी सलिलेन परिप्लुता ऋषिर्वाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं औं श्रीमार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये मधुकैटभवधौ नाम प्रथमोऽध्यायः ॐ अस्य मध्यमचरितस्य विष्णुर्ऋषिः महालक्ष्मीर्देवता उष्णिक्छन्दः शाकम्भरी शक्तिः दुर्गा बीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं महालक्ष्मी प्रीत्यर्थम् अर्थार्थे जपे विनियोगः ध्यानम् अक्षस्रक्परशु गदेषु कुलिशं पद्मं धनुः कुण्डिकां दण्डं शक्तिमसीं च चर्मजलजं घण्टासुराभाजनं शूलं पाशसुदर्शने च दधतीं हस्तैः प्रवालप्रभां सेवे सैरिव मर्दिनीमिह महालक्ष्मीं सरोजस्थितां औं म्रलीं ऋषिर्वाच देवासुरमभूद्युद्धं पूर्णमशब्दशतं पुरा महिषेऽसुराणामधिपे देवानाञ्च पुरन्दरे तत्रासुरैर्महावीर्यैर्देवसैन्यं पराजितं जित्वा च सकलान् देवानिन्द्रोऽभून्महिषासुरः ततः पराजिता देवाः पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ यथा वृत्तन्तयोस्तद्वन्महिषासुरचेष्टितं त्रिदशाः कथयामासुरदेवाभिभविस्तरं सूर्येन्द्राग्निनिलय इन्दूनां यमस्य वरुणस्य च अन्येषाञ्चाधिकारान् स स्वयमेवाधितिष्ठति स्वर्गान् निराकृताः सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वः कथितं सर्वमरारिविचेष्टितं शरणञ्च प्रपन्नाः स्मो वधस्तस्य विचिन्त्यताम् इत्थं निशम्य देवानां वचांसि मधुसूदनः चकारकोपं शम्भुश्च भ्रुकुटीकुटिलाननौ ततोऽतिकोप
उपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राम महत्तेजो ब्रह्मणः शंकरस्य च अन्येषाञ्चैव देवानां शक्रादीनां शरीरतः निर्गतौ सुमहत्तेजस्तच्चैक्यौ समगच्छत् अतीव तेजसः कूटञ्ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्तदिगन्तरम् अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्थं तदमुन्नारी व्याप्तलोकत्रयं त्वषा यदबुच्छाम्भवन्तेजस्तेना जायत तन्मुखं याम्येन चाभवन्केशा बाहवो विष्णुतेजसा सौम्येन स्तनयोर्युग्मं मध्यञ्चैन्द्रेण चाभवत् वारुणेन च जङ्घोरुनितम्बस्तेजसा भुवः ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनाञ्चकराङ्गुल्यः कौबेरेण च नासिका तस्यास्तु दन्ताः सम्भूताः प्राजापत्येन तेजसा नयनत्रितयञ्जध्ने तथा पावकतेजसा भ्रुवौ च सन्ध्ययोस्तेजश्रवणावनिलस्य च अन्येषाञ्चैव देवानां सम्भवस्तेजसां शिवा ततः समस्तदेवानां तेजो राशिः समुद्भवां तां विलोक्य मुदं प्रापुरमरां महिषारदिताः ततो देवा ददुस्तस्यै स्वानि स्वान्यायुधानि च शूलं शूलाद्विनिष्कृष्य तदौ तस्यै पिनाकधृक् चक्रैञ्च दत्तवान् कृष्णः समुत्पाट्य स्वचक्रतः शङ्खैञ्च वरुणः शक्तिं ददौ तस्यै हुताशनः मारुतो दत्तवांश्चापं बाणपूर्णे तथेषुधि वज्रमिन्द्रः समुत्पाट्य कुलिशादमराधिपः ददौ तस्यै सहस्राक्षो घण्टामैरावताद्गजात् कालदण्डाद्यमो दण्डं पाशञ्चाम्बुपतिर्ददौ प्रजापतिश्चाक्षमालान् ददौ ब्रह्माकमण्डलुं समस्तरोमकूपेषु निजरश्मीन् दिवाकरः कालश्च दत्त्वाङ्खड्गं तस्यै चर्म च निर्मलम् क्षीरोदश्चामलंहारमजरे च तथाम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तद्वद्ग्रैवेयकमनुत्तमम् अङ्गुलीयकरत्नानि समस्तास्वङ्गुलीषु च विश्वकर्मा ददौ तस्यै परश्वञ्चातिनिर्मलम् अस्त्राण्यनेकरूपाणि तथा भेद्यञ्च दौशनम् अम्लान् पङ्कजां मालां शिरस्युरसि चापराम् अददज्जलधिस्तस्यै पङ्कजञ्चातिशोभनम् हिमवान् वाहनौ सिंहौ रत्नानि विविधानि च ददावशून्यौ सुरया पानपात्रं धनाधिपः शेषश्च सर्वनागेषु महामणिविभूषितं नागहारं ददौ तस्यै धत्तेयः पृथिवीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा सम्मानितानादोच्चैः साट्टहासं मुहुर्मुहुः तस्यानादेन घोरेण कृत्स्नमापूरितन्नभः अमायतातिमहता प्रतिशब्दो महानभूत् चुक्षुभुः सकलालोकाः समुद्राश्च च कम्पिरे चचालवसुधा चेलुः सकलाश्च महीधराः जयेति देवाश्च मुदा तामूचुः सिंहवाहिनीं तुष्टूर्मुनयैश्चैनां भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारयः सन्नद्धा किल सैन्यास्ते समुत्तस्थुरुदायुधाः आह किमे तदिति क्रोधादाभाश्च महिषासुरः अभ्यधावत् तं शब्दमशेषैरसुरैर्वृतः सददर्श ततो देवीं व्याप्तलोकत्रयान्त्वषा पादाक्रान्त्यानतभुवं किरीटोल्लिखिताम्बरां क्षोभिता शेषपातालान् धनुर्जानि स्वनेन तां दिशो भुजसहस्रेण समन्ताद्व्याप्य संस्थितां ततः प्रववृते युद्धं तया देव्यासुरद्वषां शस्त्रास्त्रैर्बहुधा मुक्तैरादीपितदिगन्तरं महिषासुरसेनानीश्चिक्षुराख्यो महासुरः युधे चामरैश्चान्यैश्चतुरङ्गबलान्वितः रथानामयुतैः षड्वीरुदग्राख्यो महासुरः अयुध्यतायुतानाञ्च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैरसिलोमा महासुरः अयुतानां शतैः षड्भिर्बाष्कलो युधेरणे गजवाजिसहस्रौघैरनेकैः परिवारितः ऋतो रथानां कोट्या च युद्धे तस्मिन्न युध्यत बिडालाख्यो युतानाञ्च पञ्चाशद्भिरथायुतैः
युयुधे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतशो रथनागहयैर्वृताः युयुधुः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा हयानायञ्च वृतो युद्धे तत्राभून्महिषासुरः तोमरैर्बिन्दिपालैश्च शक्तिभिर्मुसलैस्तथा युयुधुः संयुगे देव्या खड्गैः परशुपट्टिशैः केचिच्च चिक्षिपो शक्ति केचित् पाशांस्तथा परे देवीं खड्ग प्रहारैस्तु तेतां हन्तुं प्रचक्रमुः सापि देवी ततस्तानि शस्त्राण्यस्त्राणि चण्डिका लीलयैव प्रचिच्छेद निजशस्त्रास्त्रवर्षिणी अनायस्तानना देवी स्तूयमाना सुरर्षिभिः मुमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि क्रुद्धो दूतसटो दिव्यावाहनकेसरी चचारासुरसैन्येषु वनेष्विवहुताशनः निःश्वासान् मुमुचेयांश्च युध्यमानारणैम्बिका त एव सद्यः सम्भूता गणाः शतसहस्रशः युधुस्ते परशुभिर्बिन्दिपालासिपट्टिशैः नाशयन्तो सुरगणान् देवी शक्तिपबृम्भिताः अवादयन्तपटहान् गणाः शङ्खांस्तथा परे मृदङ्गांश्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः खड्गादिभिश्च शतशो निजगान् महासुरान् पातयामास चैवान्यान् घण्टास्वन विमोहितान् असुरान् भुवि पाशेन बद्ध्वा चान्यान् कर्षयत् केचिद्विधा कृतास्तीक्ष्णैः खड्गपातैस्तथा परे विपोत्थितानिपातेन गदया भुवि शेरते वेमुश्च केचिद्रुधिरं मुसलेन भृशंहताः केचिन्निपतिता भूमौ भिन्नाः शूलेन वक्षसि निरन्तराः शरौघेण कृताः केचिद्रणाजिरे सेनानुकारिणः प्राणान् मुमुचस्त्रिदशार्दनाः केशाञ्चिद्बाहवश्चिन्नाश्चिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः विच्छिन्नजङ्घांस्त्वपरे पेतुरुर्व्यां महासुराः एकबाहुवक्षिचरणाः केचिद्देव्या द्विधा कृताः छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः नन्द्रुतुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः कबन्धांश्छिन्नशिरसः खड्गशक्तृष्टिपाणयः तिष्ठतिष्ठेति भाषन्तो देवी मन्ये महासुराः पातितैरथनागाश्वैरसुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्राभूत्समहारणः शोणितौघा महानद्यः सद्यस्तत्र प्रसुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनां क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्येक्षयं यथा वह्निस् तृणदारुमहाचयं स च सिंहो महानादमुत्सृजन्दुतकेसरः शरीरेभ्यो मरारीणामसुनीव विचिन्वति देव्यागणैश्च तैस्तत्र कृतं युद्धं तथा सुरैः यथैशान्तु तुषुर्देवाः पुष्पवृष्टिमुचोदिभिः मार्कण्डेयपुराणे सवर्णिके मन्वन्तरे देवी माहात्म्ये महिषासुरसैन्यवधो नाम द्वितीयः ॐ अथ ध्यानम् उद्यद्भानुसहस्रकान्तिमरुणक्षोमांशिरोमालिकां रक्तालिप्तपयोधराञ्जपवटीं विद्यामभीतिं वरं हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्त्रारविन्दश्रियं देवी बद्धैमांशुरत्नमुकुटौ वन्दे रविन्दस्थिताम् ऋषिर्वाच निहन्यमानं तत्सैन्यमवलोक्य महासुरः सेनानीश्चिक्षुरः कोपाद्ययौ युद्धमथाम्बिकां स देवीं शरवर्षेण ववर्षसमरे सुरः यथा मेरुगिरेः शृङ्गन्तोयवर्षेण तोयदः तस्य छित्त्वा ततो देवी लीलयैव शरोत्करान् जगान् तुरगान् बाणैर्यन्तारैञ्चैव वाजिनां चिच्छेद च धनुः सद्यो ध्वजैश्चातिसमुच्छ्रितम्
विव्याधिचैनं गात्रेषु छिन्नधन्वानमाशुगैः सच्छिन्नधन्वाविरथो हताश्वो हतसारथिः अभ्यधावत्ततो देवीं खड्गचर्मधरो सुरः शिवमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजगानभुजे सव्ये देवीमप्यतिवेगवान् तस्याः खड्गो भुजं प्राप्य पफालनृपनन्दन ततो जग्राहशूलं स कोपादरुणलोचनः चिक्षेप च ततस्तत्तु भद्रकाल्यां महासुरः जाज्वल्यमानं तेजोभिरविबिम्बमिवाम्बरात् दृष्ट्वा तदापतच्छूलं देवी शूलममुञ्चत् तच्छूलं शतधातेन नीतं स च महासुरः हते तस्मिन् महावीरे महिषस्य च मूपतौ आजगामगजारूढश्चामरस्त्रिदशार्दनः सोऽपि शक्तिं मुमोचाथ दिव्यास्तामम्बिकाद्रुतम् हुङ्काराभिहतां भूमौ पातयामास निष्प्रभां भग्नौ शक्तिं निपतितान् दृष्ट्वा क्रोधसमन्वितः चिक्षेप चामरः शूलं बाणैस्तदपि साच्छिनत् ततः सिंहः समुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैस्त्रिदशारिणा युध्यमानौ ततस्तौ तु तस्मान्नागान् महिङ्गतौ युयुधातेति संरब्धौ प्रहारैरतिदारुणैः ततो वेगात्खमुत्पत्य निपत्य च मृगारिणा करप्रहारेण शिरश्चामरस्य पृथक्कृतम् उदग्रश्चरणे देव्या शिलावृक्षादिभिर्हतः दन्तमुष्ट तलैश्चैव करालश्च निपातितः देवी क्रुद्धा गदापातैश्चूर्णयामास चोद्धतम् बाष्कलं भिन्दिपालेन बाणैस्ताम्रं तथान्धकम् उग्रास्य मुग्रवीर्यैञ्च तथैव च महानुम् त्रिनेत्रैञ्च त्रिशूलेन जघान परमेश्वरी बिडालस्यासिनाकायात् पातयामास वै शिरः दुर्धरं दुर्मुखैञ्चोभौ शरैर्निन्येयमक्षयम् एवं संक्षीयमाणे तु स्वसैन्ये महिषासुरः माहिषेण स्वरूपेण त्रासयामास ताङ्गणान् कांश्चित्तुण्डप्रहारेण कुरक्षेपैस्तथा परान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्यायञ्च विदारितान् वेगेन कांश्चिदपरान्नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयामास भूतले निपात्य प्रमथानीकमभ्यधावत् सोऽ सुरः सिंहौ हन्तुं महादेव्याः कोपञ्चक्रे ततोऽम्बिका सोऽपि कोपान्महावीर्यः कुरक्षुण्णमहीतलः शृङ्गाभ्यां पर्वतानुश्चांश्चिक्षेप च ननाद च वेगभ्रमणविक्षुण्णा महीतस्य व्यशीर्यत् लाङ्गुलेनाहतश्चावधिः प्लावयामास सर्वतः दूतशृङ्गविभिन्नाश्च खण्डं खण्डञ्ययुर्घनाः श्वासानिलास्ताः शतशो निपेतुर्नभसोऽचलाः इति क्रोधसमाद्मातमापतन्तं महासुरं दृष्ट्वा सा चण्डिका कोपं तद्वधाय तदाकरोत् साक्षिप्त्वात्तस्य वै पाशं तं बबन्ध महासुरं तत्याज माहिषं रूपं सोऽपि बद्धो महामृधे ततः सिंहो भवत्सद्यो यावत्तस्याम्बिका शिरः छिनत्ति तावत्पुरुषः खड्गपाणिरदृश्यत तत एवाशुपुरुषं देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धं ततः सोऽभून्महागजः करेण च महासिंहौ तैञ्चकर्षजगर्ज च कर्षतस्तु करं देवी खड्गेन निरकृन्तत ततो महासुरो भूयो माहिषं वपुरास्थितः तथैव क्षोभयामास त्रैलोक्यं स चराचरं ततः क्रुद्धा जगन्माता चण्डिकापानमुत्तमं पपौ पुनः पुनश्चैव जहासारूणलोचना ननर्द चासुरः सोऽपि बलवीर्यमदोद्धतः विषाणाभ्यायञ्च चिक्षेप चण्डिकां प्रतिभूधरान् सा च तान् प्रहितांस्तेन चूर्णयन्ती शरोत्करैः उवाच तं मदोद्धूतमुखरागाकुलाक्षरम् देव्युवाच गर्ज गर्ज क्षणं मूढं मधु यावत् पिबाम्यहं मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः ऋषिरुवाच एवमुक्त्वा समुत्पत्य सारूढातं महासुरं पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् ततः सोऽपि पदाक्रान्तस्तया निजमुखात् तदा
अर्धनिष्क्रांत एवा सीद्देव्या वीरेण संवृतः अर्धनिष्क्रांत एवासौ युध्यमानो महासुरः तया महासिना देव्या शिरश्छित्वा निपातितः ततो हाहाकृतौ सर्वं दैत्यसैन्यं नाशतत् प्रहर्षैञ्च परैञ्जग्मुः सकला देवतागणाः तुष्टुस्तां सुरा देवीं सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो नन्द्रुतुश्चाप्सरोगणा मार्कंडेय पुराणे सावर्णिके मन्वंतरे देवी महात्म्ये महिषासुरवधो नाम तृतीयः ओम। अथ ध्यानम् कालाभ्राभाङ्कटाक्षैररिव कुलभयदां मौलिबद्धेन्दुरेखां शङ्खैं चक्रं कृपाणं त्रिशिखमपि करैरुद्वन्तीं त्रिनेत्रां सिंहस्कन्धादिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गाञ्जयाख्यां त्रिदशपरिवृतां सेवितां सिद्धिकामैः। ऋषिर्वाच शक्रादयः सुरगणा निहतेति वीरे तस्मिन् दुरात्मनि सुरारिबले च देव्या तान्तुष्टुः प्रणतिनम्रशिरोदरांसा वाग्भिः प्रहर्षकुलकोद्गमचारुदेहाः देव्या यया ततमिदैं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेवमहर्षिपूज्यां भक्त्या नताः स्म विदधातु शुभानि सानः यस्याः प्रभावमतुलं भगवानन्तो ब्रह्मा हरश्च नहि वक्तुमलं बलैञ्च सा चण्डिकाखिल जगत्परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु या श्रीः स्वयं सुकृतिनां भवनेष्वलक्ष्मीः पापात्मनां कृतधियां हृदयेषु बुद्धिः श्रद्धा सतां कुलजनप्रभवस्य लज्जा तान्त्वान्नताः स्म परिपालय देवि विश्वं किं वर्णयाम तव रूपमचिन्त्यमेतत् किञ्चातिवीर्यमसुरक्षयकारि भूरि किञ्चाहवेषु चरितानि तवातियानि सर्वेषु देव्यसुरदेवगणादिकेषु हेतुः समस्तजगतान् त्रिगुणापि दोषैर्न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदैं जगदंशभूत मव्याकृता हि परमा प्रकृतिस्तु माद्या यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मुखेषु देवि स्वाहा शिवै पितृगणस्य च तृप्तिहेतुरुच्चार्यसे त्वमत एव जनैः स्वदा च या मुक्तिहेतुरविचिन्त्य महाव्रतात्वमभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासिसा भगवती परमा हि देवी शब्दात्मिकासु विमलर्घ्यजुषान्निधान मुद्गीथरम्यपदपाठवतायञ्च साम्नां देवी त्रयी भगवती भवभावनाय वार्तासि सर्वजगतां परमार्तिहन्त्री मेधासि देवि विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनवरसङ्गा श्रीः कैटभारि हृदयैककृतादिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्ररुतमात्तरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवि कुपितं भ्रुकुटीकरालमुद्यच्छ शाङ्कसदृशच्छवियन्न सद्यः प्राणान्मुमोच महिषस्तदतीव चित्रं कैर्जीव्यते हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवती भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतदधुनैव यदस्तमेतन्नीतं बलं सुविपुलं महिषासुरस्य ते सम्मता जनपदेषु धनानि तेषां तेषां यशांसि न च सीदति बन्धुवर्गः धन्यास्त एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवती प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्माण्यत्यादृतः प्रतिदिनं सुकृती करोति स्वर्गं प्रयाति च ततो भवती प्रसादाल्लोकत्रयेऽपि फलदाननु देवि तेन दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्तैः स्मृता मतिमतीव शुभान् ददासि दारिद्र्यदुःखभयहारिणिका त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता एभिर्हतैर्जगदुपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं सङ्ग्राममृत्युमधिगम्य दिवं प्रयान्तु मत्
वेति नून महितान विनिहंसि देवी दृष्ट्वैव किन्न भवति प्रकरोति भस्म सर्वासुरान ऋषु यत् प्रहिणोषि शस्त्रम लोकान प्रयान्तु रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति तेष्वहितेषु साध्वी खड्गप्रभा निकर विस्फुरणैस्तथोग्रैः शूलाग्रकान्ति निवहेन दृशोऽसुराणां यन्नागता विलयमौषुमदिन्दुखण्ड योग्यानन्तव विलोकयतान्तदेतत् दुर्वृत्तवृत्तशमनन्तव देवी शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यञ्च हन्तृहृतदेव पराक्रमाणां वैरिष्वपि प्रकटितैव दयात्वयेत्थं केनोपमा भवतु तेऽस्य पराक्रमस्य रूपञ्च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्ट्वा त्वय्येव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीता दिवं रिपुगणाभयमप्यपास्तमस्माकमुन्मदसुरारिभवन्नमस्ते शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्मनेन नः पाहि चापज्जानि स्वरेण च प्राच्यां रक्ष प्रतीच्यायञ्च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तथेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराणि तैरक्षास्मांस्तथा भुवम् खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तुतासुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतान्धात्री तथा गन्धानुलेपनैः भक्त्या समस्तैस्त्रिदशैर्दिव्यैर्धूपैः सुधूपिता प्राहप्रसादसुमुखी समस्तान् प्रणतान् सुरान् देव्युवाच प्रियतां त्रिदशाः सर्वे यदस्मत्तोऽभिवाञ्छितं देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयन्यहतः शत्रुरस्माकं महिषासुरः यदि चापि वरो देयस्त्वयास्माकं महेश्वरी संस्मृता संस्मृता त्वन्नो हिंसेथाः परमापदः यश्च मर्त्यस्तवैरेभिस्त्वांस्तोष्यत्यमलानने तस्य वित्तर्दिविभवैर्धनदारादिसम्पदां वृद्धये स्मत्प्रसन्ना त्वं भवेथाः सर्वदाम्बिके ऋषिर्वाच इति प्रसादिता देवैर्जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृप इत्येतत्कथितं भूप सम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रैः तैषिणी पुनश्च गौरी देहात् सा समुद्भूता यथा भवत् वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानामुपकारिणी तच्छृणुष्व मया ख्यातं यथावत् कथयामि ते अर्लीं औं श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये शक्रादिस्तुतिर्नाम चतुर्थः औं ॐ अस्य उत्तमचरितस्य रुद्रऋषिः महासरस्वती देवता अनुष्टुप् छन्दः भीमा शक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं महासरस्वती प्रीत्यर्थं कामार्थे जपे विनियोगः अथ ध्यानम् घण्टाशूलहलानिशङ्कमुसले चक्रन्दनुस्सायकं हस्ताब्जैर्दधतीङ्घनान्त विलसच्चीतांशुतुल्यप्रभां गौरीदेहसमुद्भवान् त्रिजगतामाधारभूतां महा पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम् औं क्लीं ऋषिर्वाच पुरा शुम्भनिशुम्भाभ्याम् असुराभ्यां शचीपतेः त्रैलोक्यं यज्ञभागाश्च रुतामदबलाश्रयात् तावेव सूर्यतां तद्वद अधिकारं तथैन्दवं कौबेरमथयाम्यञ्च चक्राते वरुणस्य च तावेव पौनरद्धिं च चक्रतुर्वन्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्याः पराजिताः कृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजितां
तयास्माकं वरो दत्तो यथापत्सु स्मृताखिलाः भवतान्नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा हिमवन्तं नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुः देवावूचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मदां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्द्रूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतामृद्ध्यै सिद्ध्यै कूर्म्यै नमो नमः नैऋत्यै भूभृताल्लक्ष्म्यै शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु
भूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानाञ्चाखिलेषु या भूतेषु सततन्तस्यै व्याप्त्यै देव्यै नमो नमः। चितिरूपेण या कृत्स्नमेतद्व्याप्यस्थिता जगत् नमस्तस्यै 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 नमो नमः। चितिरूपेण या कृत्स्नमेतद्व्याप्यस्थिता जगत् नमस्तस्यै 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 नमो नमः। चितिरूपेण या कृत्स्नमेतद्व्याप्यस्थिता जगत्
नमस्तस्यै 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 नमो नमः। स्तुतासुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः या साम्प्रतं चोद्धत दैत्यतापि तैरस्माभिरीशा च सुरैर्नमस्यते या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः। ऋषिर्वाच एवंस्तवाभियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययौ तो ये जाह्नव्यानृपनन्दन सा ब्रवित्तान् सुरान् शुभ्रुर्भवद्भिः स्तूयतेऽत्रका शरीरकोशतश्चास्याः समुद्भूता ब्रवीच्छिव स्तोत्रं ममैतत्क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यत्तस्याः पार्वत्या निःसृताम्बिका कौशिकीति समस्तेषु ततो लोकेषु गीयते तस्या विनिर्गतायान्तु कृष्णाभूत् सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च भृत्यौ शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता सातीव सुमनोहरा काप्यास्ते स्त्री महाराज भासयन्ती हिमाचलं नैव तादृक् क्वचिद्रूपं दृष्टं केनचिदुत्तमम् ज्ञायतां काप्यसौ देवी गृह्यतां चासुरेश्वर स्त्रीरत्नमती चार्वंगी द्योतयंती दिशस्त्विषा सा तु तिष्ठति दैत्येन्द्र तां भवान् द्रष्टुमर्हति यानि रत्नानि मणयो गजाश्वादीनि वै प्रभो त्रैलोक्ये तु समस्तानि सांप्रतं भान्ति ते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्चैः श्रवाहयः विमानौ हंससंयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीद्वेदसोद्भुवम् निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीं ददौ चाब्धिर्मालामम्लान् पङ्कजाम् छत्रन्ते वारुणङ्गेः काञ्चनस्रावि तिष्ठति तथा यंस्यन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिदा नाम शक्तिरीश त्वया हता पाशः सलिलराजस्य भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजाताश्च समस्ता रत्नजातयः वह्निरपि ददौ तुभ्यमग्निशौचे च वाससी एवं दैत्येन्द्ररत्नानि समस्तान्यारुतानि ते स्त्रीरत्नमेषा कल्याणी त्वया कस्मान्न गृह्यते। ऋषिवाच निशम्येति वचः शुम्भः सतदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येति सम्प्रीत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने तायिञ्च देवीं ततः प्राह श्लक्ष्णन् मधुरया गिरा। दूत उवाच देवी दैत्येश्वरः शुम्भस्त्रैलोके परमेश्वरः दूतोऽहं प्रेषितस्तेन त्वत्सकाशमिहागतः अव्याहताज्ञः सर्वासु यः सदा देवयोनिषु निर्जिताखिलदैत्यारिः स यदा शृणुष्व तत् मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानहं सर्वानुपाश्नामि पृथक् पृथक् त्रैलोक्ये वररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नैश्च ऋतं देवेन्द्रवाहनं क्षीरोदमथनोद्भूतमश्वरत्नं ममामरैः उच्चैः श्रवससंज्ञं तत्प्रणिपत्य समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने स्त्रीरत्नभूतान् त्वां देवि लोके मन्यामहे वयम् सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयं मा वा ममानुजं वापि निशुम्भमुरुविक्रमं भजत्वं चञ्चलापाङ्गी रत्नभूतासि वैयतः परमैश्वर्यमतुलं प्राप्स्यसे मत्परिग्रहात् एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रज। ऋषिर्वाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रायै दन्धार्यते जगत् देव्युवाच सत्यमुक्तं त्वया नात्र
मिथ्या किंचित्वयोदितं त्रैलोक्याधिपति शुंभो निशुंभश्चापि तादृशः किं त्वत्र यत् प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो माञ्जयति संग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छतु शुंभोत्र निशुंभो वा महाबलः माञ्जित्वा किञ्चिरेणात्र पाणिं गृह्णातु मे लघु दूत उवाच अवलिप्तासि मयि वन्त्वं देवि ब्रूहि ममाग्रतः त्रैलोक्ये कः पुमांस्तिष्ठेदग्रे शुंभनिशुंभयोः अन्येषामपि दैत्यानां सर्वे देवानवयुधि तिष्ठन्ति सम्मुखे देवि किं पुनस्त्रित्वमेकिका इन्द्राद्याः सकला देवास्तस्तुरेषान्न संयुगे शुम्भादीनां कथं तेषां स्त्री प्रयास्यसि सम्मुखं सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः केशाकर्षणनिर्धूतगौरवामागमिष्यसि देव्युवाच एवमेतद्बली शुम्भो निशुम्भश्चापि तादृशः किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सत्वं गच्छमयोक्तन्ते यदेतत्सर्वमादृतः तदा चक्ष्वा सुरेन्द्राय स च युक्तं करोतु यत् मार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये देवी दूतसंवादो नाम पञ्चमः ॐ नागाधीश्वर विष्टरां फणिफणोत्तं सूरुरत्नावली भास्वद्देहलतां दिवाकर निभान् नेत्रत्रयोद्भासितां माला कुंभकपाल नीरजकरां चंद्रार्द्रचूडां परां सर्वज्ञेश्वर भैरवांक निलयां पद्मावतीं चिंतये ऋषिर्वाच इत्याकर्ण्य वचो देव्याः सदूतो मर्षपूरितः समाचष्ट समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यम् आकर्ण्यासुरराट्टतः सक्रोधः प्राह दैत्यानामधिपं धूम्रलोचनं हे धूम्रलोचना श्रुत्वं स्वसैन्यपरिवारितः तामानय बलाद्दुष्टाङ्केशाकर्षण विह्वलाम् तत्परित्राणदः कश्चिद्यदिवोत्तिष्ठते परः सहन्तव्यो मरो वापि यक्षो गन्धर्व एव वा ऋषिरुवाच तेनाज्ञप्तस्ततः शीघ्रं स दैत्यो धूम्रलोचनः वृतः षष्ठ्या सहस्राणां सुराणां द्रुतययौ स दृष्ट्वा तां ततो देवीं तुहिनाचल संस्थितां जगादोच्चैः प्रयाहीति मूलं शुम्भनिशुम्भयोः न चेत् प्रीत्याद्य भवति मद्भर्तारमुपैष्यति ततो बलान्नयाम्येष केशाकर्षणविह्वलां देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंपृतः बलान्नयसि मामेवं ततः किं ते करोम्यहं ऋषिर्वाच इत्युक्त सोऽभ्यधावत्तामसुरो धूम्रलोचनः हुङ्कारेणैव तं भस्म सा चकाराम्बिका तदा अथ क्रुद्धं महासैन्यमसुराणां तथाम्बिका ववर्षसायकैस्तीक्ष्णैस्तथा शक्तिपरश्वधैः ततो दुतसटः कोपात् कृत्वा नादौ सुभैरवं पपातासुरसेनायां सिंहो देव्याः स्ववाहनः कांश्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रान्त्या चाधरेणान्यान् जघान स महासुरान् केशाञ्चित्पाटयामास नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि कृतवान् पृथक् विच्छिन्नबाहुशिरसः कृतास्तेन तथा परे पपौ च रुधिरं कोष्ठादन्येषां दुतकेसरः क्षणेन तद्बलं सर्वं क्षयन्नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरं देव्या निहतं धूम्रलोचनं बलैञ्च क्षयितं कृत्स्नं देवी केसरिणा ततः चुकोपदैत्याधिपतिः शुम्भः प्रस्फुरिताधरः आज्ञापयामास च तौ चण्डमुण्डौ महासुरौ हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च सा समान्यताल्लघु केशेष्वाकृष्यबद्ध्वा वा
यदि वह संशयो युधि तदाशेषायुधैः सर्वैरसुरैर्विनिहन्यताम् तस्यां हतायां दुष्टायां सिंहे च विनिपातिते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकां मार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये शुम्भनिशुम्भसेनानी धूम्रलोचनवधो नाम षष्ठोऽध्यायः ॐ ध्यायेयं रत्नपीठे शुककलपठितं शृण्वतीं श्यामलाङ्गीं न्यस्तैकाङ्घ्रिं सरोजे शशिकलधरां वल्लकीं वादयन्तीं कहलाराबद्धमालान्यमितविलसच्चोलिकां रक्तवस्त्रां मातङ्गीं शङ्खपात्रां मधुरमधुमदायीं चित्रकोद्भासि बालां ऋषिर्वाच अज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेतायुरभ्युद्यतायुधाः ददृशुस्ते ततो देवीमीषद्धासां व्यवस्थितां सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुमुद्यमै चक्रुरुद्यताः आकृष्टचापासिधरास्तथान्ये तत्समीपगाः ततः कोपैञ्चकारोच्चैरम्बिका ता नरीन् प्रति कोपेन चास्या वदनम् मशीवर्णमभूत् तदा ब्रुकुटीकुटिलात्तस्या ललाटफलकादृतं कालीकरालवदना विनिष्क्रान्तासि पाशिनी विचित्रखट्वाङ्गधरा नरमाला विभूषणा द्वीपिचर्मपरीधाना शुष्कमांसातिभैरवा अतिविस्तारवदना जिह्वालनभीषणा निमग्ना रक्तनयना नादापूरितदिङ्मुखा सा वेगेनाभिपतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षयत तद्बलं पार्ष्णिग्राहाङ्कुशग्राहयोधघण्टा समन्वितान् समादायैकहस्तेन मुखे चिक्षेपवारणान् तथैव योधन्तुरगैरथं सारथिनासः निक्षिप्य वक्त्रे दशनैश्चर्वयन्त्यतिभैरवम् एकैजग्राहकेशेषु ग्रीवायामथ चापरं पादेनाक्रम्य चैवान्यमुरसान्यमपोथयत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथा सुरैः मुखेन जग्राहरुषा दशनैर्मथितान्यपि बलिनां तद्बलं सर्वमसुराणां दुरात्मनां ममर्दा भक्ष्यच्चान्यानन्यांश्चात्ताडयत्तदा असिनान्यहताः केचित् केचित् खट्वाङ्गताडिताः जग्मुर्विनाशमसुरा दन्ताग्राभिहतास्तथा क्षणेन तद्बलं सर्वमसुराणां निपातितं दृष्ट्वा चण्डौ विदुद्रावतां कालीमतिभीषणां शरवर्षैर्महाभीमैर्भीमाक्षीन्तां महासुरः छादयामास चक्रैश्च मुण्डः क्षिप्तैः सहस्रशः तानि चक्राण्यनेकानि विषमानानि तन्मुखं बभूर्यथार्कबिम्बानि सुबहूनि घनोदरं ततो जहासातिरुषा भीमं भैरवनादिनी कालीकरालवदना दुर्दर्शदशनोज्ज्वला उत्थाय च महासिंहं देवी चण्डमधावत् गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्छिनत् अथ मुण्डोऽभ्युधावत्तान् दृष्ट्वा चण्डं निपातितम् तमप्यपातयद्भूमौ सा खड्गाभिहतं रुषा हतशेषं ततः सैन्यं दृष्ट्वा चण्डं निपातितं मुण्डैञ्च सुमहावीर्यं दिशो भेजे भयातुरं शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टहासमिश्रमभ्येत्य चण्डिकां मया तवात्रोपहृतौ चण्डमुण्डौ महापशु युद्धयज्ञे स्वयं शुम्भं निशुम्भैञ्च हनिष्यसि ऋषुवाच तावानीतौ ततौ दृष्ट्वा चण्डमुण्डौ महासुरौ उवाच कालीं कल्याणी ललितैं चण्डिकावचः यस्माच्चण्डैञ्च मुण्डैञ्च गृहीत्वा त्वमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यसि मार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये चण्डमुण्डवधो नाम सप्तमः ॐ
अरुणांक करुणातरंगिताक्षीं धृतपाशांकुशबाणचापहस्तां अणिमादिभिरावृतां मयूखैरहमित्येव विभावये भवानीं। ऋषिर्वाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षैतेष्वसुरेश्वरः ततः कोपपराधीन चेताः शृम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेश अद्य सर्वबलैर्दैत्याः षडशीतिः रुदायुधाः कम्बूनाञ्चतुरशीतिर्निर्यान्तु स्वबलैर्वृताः कोटिवीर्याणि पञ्चाशदसुराणाङ्कुलानि वै शतङ्कुलानि धौम्राणान् निर्गच्छन्तु ममाज्ञया। कालकादौर्धामौर्वाः कालिकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम। इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्यसहस्रैर्बहुभिर्वृतः। आयान्तैञ्चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं जास्वनैः पूरयामास धरणी गगनान्तरं। ततः सिंहो महानादमतीव कृतवान् नृप घण्टास्वनेन तान्नादानम्बिका चोपबृंवयत्। धनुर्जा सिंहघण्टानान्नादापूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानना। तन्निनादमुपश्रुत्य दैत्यसैन्यैश्चतुर्दिशं देवी सिंहस्तथा काली सरोषैः परिवारिताः। एतस्मिन्नन्तरे भूप विनाशाय सुरद्वषां भवायामरसिंहानामतिवीर्यबलान्विताः। ब्रह्मेश गुह विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकाययुः। यस्य देवस्य यद्रूपं यथाभूषणवाहनं तद्वदेव हि तच्छक्तिरसुरान् योद्धुमाययौ। हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणीत्यभिधीयते। माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना। योद्धुमभ्याययौ दैत्यानम्बिका गुहरूप तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदा शार्ङ्गखड्गहस्ताभ्युपाययौ। यज्ञवाराहमतुलं रूपं या विभ्रतो हरेः शक्तिः साप्याययौ तत्र वाराहीं बिभ्रतीतनुम्। नारसिंही नृसिंहस्य बिभ्रती सदृशं वपुः प्राप्ता तत्र सटाक्षेप क्षिप्तनक्षत्रसंहतिः। वज्रहस्ता तथैवैन्द्री गजराजो परिस्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा। ततः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यन्तामसुराः शीघ्रं मम प्रीत्याः चण्डिकां। ततो देवी शरीरात्तु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवाशतनिनादिनी। सा चाह धूम्रजटिलमीशानमपराजिता दूतत्वं कच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः। ब्रूहि शुम्भन्निशुम्भञ्च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः। त्रैलोक्यमिन्द्रो लभतान् देवाः सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छत। बलावले पादथ चेद् भवन्तो युद्धकाङ्क्षिणः तदागच्छत तृप्यन्तु मच्छिवाः पिशितेन वः। यतो नियुक्त तो दौत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिंस्ततः सा ख्यातिमागता। तेऽपि श्रुत्वा वचो देव्या शर्वाख्यातं महासुराः अमर्षा पूरिता जग्मुर्यत्र कात्यायनी स्थिता। ततः प्रथममेवाग्रे शरशक्तृष्टिवृष्टिभिः ववर्षुरुद्धतामर्षास्तान् देवीमरारयः। सा च तान् प्रहितान् बाणाञ्चूलशक्तिपरश्वधान् चिच्छेदलीलयाद्मात् धनुर्मुक्तैर्महेषुभिः। तस्याग्रतस्तथा काली शूलपातविदारितान् खट्वाङ्गपोथितांश्चारीन् कुर्वती व्यचरत्तदा। कमण्डलुजलाक्षेप हतवीर्यान् हतौजसः
ब्रह्माणि चाकरोच्छत्रुन् येनेन स्मृतावती माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्याञ्जघानकौमारी तथा शक्त्यातिकोपना ऐन्द्रीकुलिशपातेन शतशो दैत्यदानवाः पेतुर्विदारिताः पृथ्व्यां वृदिरोघप्रवर्षिणः तुण्डप्रहारविध्वस्ता दंष्ट्राग्रक्षतवक्षसः वाराहमूर्त्या न्यपतंश्चक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्ष्यन्ती महासुरान् नारसिंही च चाराजौ नादापूर्णदिगन्तरा चण्डाट्टहासैरसुराः शिवदूत्यभिदूषिताः पेतुः पृथिव्यां पतितांस्तांश्च खादात् सा तदा इति मातृगणं क्रुद्धं मर्दयन्तं महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नेषुर्देवारिसैनिकाः पलायन परान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यान् तत्प्रमाणो महासुरः युयुधे सगदा पाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् कुलिशेनाहतस्याशु बहुशुस्रावशोणितं समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चापि युयुधुस्तत्र पुरुषारक्तसम्भवाः समं मातृभिरत्युग्रशस्त्रपातातिभीषणं पुनश्च वज्रपातेन क्षतमस्य शिरो यदा ववाह रक्तं पुरुषास्ततो जाताः सहस्रशः वैष्णवी समरे चैनैश्चक्रेणाभिजघानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरं वैष्णवीचक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जघानकौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गदया दैत्यः सर्वा एवाहनत् पृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः तस्याहतस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वैरक्तौघस्तेनासञ्चतशोऽसुराः तैश्चासुरासृक्सम्भूतैरसुरैः सकलैं जगत् व्याप्तमासीत् ततो देवाभयमाजग्मुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरम् उवाच कालीं चामुण्डे विस्तीर्णौ वदनं कुरु मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिना भक्षयन्ती चरणे तदुत्पन्नान् महासुरान् एवमेष क्षयन् दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्र न चोत्पत्स्यन्ति चापरे इत्युक्त्वा तान् ततो देवी शूलेनाभिजघान तं मुखेन काली जगृहे रक्तबीजस्य शोणितं ततो सा वा जघानाथ गदया तत्र चण्डिकां न चास्या वेदनाञ्चक्रे गदापातोल्पिकामपि तस्याहतस्य देहात्तु बहुशुस्रावशोणितं यतस्ततस्तदवक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता ये स्या रक्तपातान् महासुराः तांश्च खादाथ चामुण्डा पपौ तस्य च शोणितं देवी शूलेन वज्रेण बाणैरसिभिरुष्टिभिः जघान रक्तबीजं तैञ्चामुण्डा पीतशोणितम् सपपातमहीपृष्ठे शस्त्रसङ्घसमाहतः नीरक्तश्च महीपालरक्तबीजो महासुरः ततस्ते हर्षमतुलमवापुस्त्रिदशानृप तेषां मातृगणो जातो ननर्ता शृङ्गदोद्धतः मार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये रक्तबीजवधोष्टमः ॐ।
बन्धूककाञ्चन निभौ रुचिराक्षमालां पाशाङ्कुशौ च वरदान् निजबाहुदण्डैः बिभ्राणमिन्दुशकलाभरणं त्रिनेत्रम् अर्धाम्बिकेशमनिशौ वपुराश्रयामीं राजुवाच विचित्रमिदमाख्यातं भगवन्भवता मम दिव्याश्चरितमाहात्म्यौ रक्तबीजवधाश्रितं भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपातिते चकारशुम्भो यत्कर्म निशुम्भश्चातिकोपनः ऋषिरुवाच चकारकोपमतुलं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हतेष्वन्येषु चाहवे हन्यमानं महासैन्यौ विलोक्यामर्षमुद्वहन् अभ्यधावन् निशुम्भोऽथ मुख्यया सुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दष्टौष्टपुटाः क्रुद्धा हन्तुं देवीमुपाययुः आजगाम महावीर्यः शुम्भोऽपि स्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धन्तु मातृभिः ततो युद्धमतीवासीद् देव्याः शुम्भनिशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः चिच्छेदास्तां शरांस्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ निशुम्भो निशितं खड्गैं चर्मचादाय सुप्रभम् अताडयन् मूर्ध्नि सिंहं देव्या वाहनमुत्तमं ताडिते वाहने देवी क्षुरप्रेणासि मुत्तमं निशुम्भस्याशुचिच्छेद चर्मचाप्यष्टचन्द्रकं छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेप सोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागतां कोपाध्मातो निशुम्भोऽथ शूलैञ्जग्राहदानवः आयान्तं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आविध्यात् गदांसोऽपि चिक्षेपचण्डिकां प्रति सापि देव्यास्त्रिशूलेन भिन्ना भस्मत्वमागता ततः परशुहस्तन्तमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले तस्मिन्निपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातर्यतीव संक्रुद्धः प्रययौ हन्तुमम्बिकां सरथस्थस्तथात्युच्चैर्गृहीतपरमायुधैः भुजैरष्टाभिरतुलैर्व्याप्याशेषं बभौ नभः तमायान्तं समालोक्य देवी शङ्खमवादयत् जाशब्दं चापि धनुषश्चकारातीव दुःसहम् पूरयामास ककुभो निजघण्टास्वनेन च समस्तदैत्यसैन्यानां तेजोवध विधायिना ततः सिंहो महानादैस्त्याजितेभ महामदैः पूरयामास गगनङ्गान् तथैव दिशो दश ततः काली समुत्पत्य गगनं क्ष्माम ताडयत् कराभ्यां तन्निनादेन प्राक्स्वनास्तेति रोहिताः अट्टाट्टहासमशिवं शिवदूती चकारः तैः शब्दैरसुरास्त्रेषु शुम्भः कोपं परञ्ययौ दुरात्मौस्तिष्ठतिष्ठेति व्याजहाराम्बिका यदा तदा जयेत्यभीतं देवैराकाशसंस्थितैः शुम्भेनागत्यया शक्तिर्मुक्ता ज्वालातिभीषणा आयान्ती वह्निकूटाभासा निरस्ता महोल्कया सिंहनादेन शुम्भस्य व्याप्तल्लोकत्रयान्तरम् निर्घातनिःस्वनो घोरो जितवानवनीपते शुम्भमुक्ताञ्छरान् देवी शुम्भस्तत्प्रहिताञ्छरान् चिच्छेदस्वशरैरुग्रैः शतशोऽथ सहस्रशः ततः सा चण्डिका क्रुद्धा शूलेनाभिजघानतम् स तदाभिहतो भूमौ मूर्च्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुकः आजघान शरैर्देवीं कालीं केसरिणं तथा पुनश्च कृत्वा बाहूनाम युतन्दनुजेश्वरः चक्रायुधेन दितिजश्चादयामास चण्डिकां ततो भगवती क्रुद्धा दुर्गा दुर्गार्तिनाशिनी चिच्छेददेवी चक्राणि स्वशरैः सायकांश्च तान्
ततो निशुंभो वेगेन गदामादाय चंडिकाम् अभ्यधावत वै हन्तुं दैत्य सैन्य समावृतः तस्यापतत एवाशु गदाइंचिच्छेद चंडिका खड्गेन शितधारेण स च शूलं समाददे शूलहस्तं समायान्तं निशुंभमरार्दनं हृदि विव्याधशूलेन वेगाविद्धेन चंडिका भिन्नस्य तस्य शूलेन हृदयान्निःसृतोपरः महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्क्रामतो देवी प्रहस्य स्वनवत्ततः शिरश्चिच्छेदखड्गेन ततो सावपतद्भुवि ततः सिंहश्च खादोग्र दंष्ट्राक्षुण्ण शिरोधरान् असुरांस्तांस्तथा काली शिवदूति तथा परान् कौमारी शक्ति निर्भिन्ना केचिन्नेशुर्महासुराः ब्रह्माणि मंत्रपूतेन तोयेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्ना पेतुस्तथा परे वाराही तुंडघातेन केचिच्चूर्णीकृता भुवि खंडं खंडैञ्च चक्रेण वैष्णव्यादानवाः कृताः वज्रेण चैन्द्रिहस्ताग्र विमुक्तेन तथा परे केचिद्विनेशुरसुराः केचिन्नष्टा महाहवात् भक्षिताश्च परे काली शिवदूति मृगाधिपैः मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये निशुम्भवदो नमः ॐ उत्तप्त हेम रुचिराव रविचंद्रवन्नी नेत्रांधनुश्शरयुतांकुशपाशशूलम् रम्यैर्भुजैश्च ददतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि धृतेन्दुलेखां ऋषिर्वाच निशुम्भन्यतं दृष्ट्वा भ्रातरं प्राणसंमितं हन्यमानं बलैञ्चैव शुम्भः क्रुद्धो ब्रवीद्वचः बलावलेपदुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युध्यसे चातिमानिनी देव्युवाच एकैवाहं जगत्यत्र द्वितीया काममापरा पश्यैता दुष्टमय्येव विशन्त्यो मद्विभूतयः ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयं तस्या देव्यास्तनौ जग्मूरेकैवासीत् तदाम्बिका देव्युवाच अहं विभूत्या बहुभिः रिहरूपैर्यदा स्थिता तत्संवृतं मयैकैव तिष्ठाम्याजौ स्थिरो भव ऋषिर्वाच ततः प्रववृते युद्धं देव्याः शुम्भस्य चोभयोः पश्यतां सर्वदेवानामसुराणाञ्च दारुणं शर्वर्षैः शितैः शस्त्रैस्तथा चास्त्रैः सुदारुणैः तयोर्युद्धमभूद्भूयः सर्वलोकभयङ्करम् दिव्यान्यस्त्राणि शतशो मुमुचेयान्यथाम्बिका बभञ्जतानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्जलीलयैवोग्रहुङ्कारोच्चारणादिभिः ततः शरशतैर्देवी माच्छादयत सोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथा ददे चिच्छेददेवी चक्रेण तामप्यस्य करे स्थिताम् ततः खड्गमुपादाय शतचन्द्रैञ्च भानुमत् अभ्यधावत् तान् देवीन् दैत्यानामधिपेश्वरः तस्यापतत एवाशु खड्गैञ्चिच्छेदचण्डिका धनुर्मुक्तैः शितैर्बाणैश्चर्मचार्ककरामलम् अश्वांश्च पातयामास रथं सारथिना सह हताश्वः स तदा दैत्यश्चिन्नद्धन्वा विसारथिः जग्राहमुद्गरं घोरमम्बिका निधनोद्यतः चिच्छेदापततस्तस्य मुद्गरं निशितैः शरैः तथापि सोऽभ्युधावत्तां मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्तैञ्चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभितो निपपातमहीतले स दैत्यराजः सहसा पुनरेव तथोत् स्थितः उत्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः तत्रापि सा निराधारा युधे तेन चण्डिका
तत्रापि सा निराधारायुधे तेन चण्डिका न्युद्धं खेतदा दैत्यश्चण्डिका च परस्परं चक्रतुः प्रथमं सिद्धमुनिविस्मयकारकं ततो न्युद्धं सुचिरं कृत्वा तेनाम्बिकासः उत्पाट्य भ्रामयामास चिक्षेपधरणीतले सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगवान् अभ्यधावत दुष्टात्मा चण्डिका निधनेच्छया तमायान्तं ततो देवी सर्वदैत्यजनेश्वरं जगत्यां पातयामास भित्त्वा शूलेन वक्षसि सगतासु पपातोर्व्यान् देवी शूलाग्रभिक्षतः चालयन् सकलां पृथ्वीं साब्धिद्वीपां सपर्वतां ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतीवाप निर्मलैं चाभवन्नभः उत्पातमेघाः सोल्काये प्रागा संस्ते शमययुः सरितो मार्गवाहिन्यस्तथा संस्तत्र पातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वाललितै जगुः अवादयंस्तथैवान्ये नन्द्रुतुश्चाप्सरोगणाः वहुः पुण्यास्तथा वाताः सुप्रभो भूद्दिवाकरः मार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये शुम्भवधो नाम दशमः ॐ बालरविद्युतिमिन्दुकिरीटान्तुङ्कुचान्नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाशाभीतिकरां प्रभजे भुवनेशीम् ऋषिर्वाच देव्याः ते तत्र महासुरेन्द्रे सेन्द्राः सुरावन्निपुरोगमास्तां कात्यायनीं तुष्टुवृष्टलाभात् विकाशिवक्त्राब्जविकासिताशाः देवीः प्रपन्नार्तिहरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वं त्वमीश्वरी देवी चराचरस्य आधारभूता जगतस्त्वमेका महीस्वरूपेण यतः स्थितासि अपांस्वरूपस्थितया त्वयैतद्दाप्यायते कृत्स्नमलङ्ग्यवीर्ये त्ववैष्णवीशक्तिरनन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेतत्त्वं वै प्रसन्ना भुवि मुक्तिहेतुः विद्याः समस्तास्तव देवि वेदाः स्त्रियः समस्ताः सकला जगत्सु त्वयैकया पूरितमम्बयैतत् का ते स्तुतिस्तव्यपरापरोक्तिः सर्वभूता यदा देवि भुक्तिमुक्तिप्रदायिनी त्वं स्तुता स्तुतये का वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदे देवि नारायणि नमोऽस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरतौ शक्ते नारायणि नमोऽस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरि नारायणि नमोऽस्तुते सृष्टिः स्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणि नमोऽस्तुते शरणागतदीनार्त परित्राणपरायणे सर्वस्यार्तिहरे देवि नारायणि नमोऽस्तुते हंसयुक्तविमानस्थे ब्रह्माणी रूपधारिणी कौशाम्बक्षरिके देवि नारायणि नमोऽस्तुते त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमोऽस्तुते मयूरकुक्कुटवृते महाशक्तिधरे नघे कौमारी रूपसंस्थाने नारायणि नमोऽस्तुते शङ्खचक्रगदाशार्ङ्गगृहीतपरमायुधे प्रसीदवैष्णवीरूपे नारायणि नमोऽस्तुते गृहीतोग्रमहाचक्रे दंष्ट्रोद्धृतवसुन्दरे वराहरूपिणि शिवे नारायणि नमोऽस्तुते नृसिंहरूपेणोग्रेण हन्तुं दैत्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तुते किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे चैन्द्री नारायणि नमोऽस्तुते शिवदूतीस्वरूपेण हतदैत्यमहाबले घोररूपे महारावे
नारायणी नमोस्तुते दौष्ट्राकरालवदने शिरोमाला विभूषणे चामुंडे मुंडमथने नारायणी नमोस्तुते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टि स्वधे ध्रुवे महारात्रि महामाये नारायणी नमोस्तुते मेधे सरस्वतीवरे भूतिबाभ्रवितामसि न्यते त्वं प्रसीदेशे नारायणी नमोस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिस्समन्विते भयेभ्यस्त्राहिनो देवी दुर्गे देवी नमोस्तुते एतत्ते वदनौ सौम्यल्लोचनत्रयभूषितं पातु नः सर्वभूतेभ्य कात्यायनी नमोस्तुते ज्वालाकरालमत्युग्रमशेषासुरसूदनं त्रिशूलं पातु नो भीतेर्भद्रकाली नमोस्तुते हिनस्ति दैत्यतेजांसि स्वनेनापूरे या जगत् सा घंटा पातु नो देवी पापेभ्यो नः सुतानिव असुरासृक्वसा पंकचर्चितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चंडिके त्वान्नता वयम् रोगान् शेषान् पहंसि तुष्टा रुष्टा तु कामान् सकलान् भीष्टान् त्वामाश्रितानान्न विपन्नराणां त्वामाश्रितायाश्रयतां प्रयान्ति एतत्कृतं यत्कदनन्त्वयाद्य धर्मद्विषान् देवि महासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं कृत्वाम्बिके तत्प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु च का त्वदन्या मम त्वगर्तेति महान्धकारे विभ्राम यस्येतदतीव विश्वं रक्षांसि यत्रोग्रविषाश्च नागा यत्रारयो दस्यु बलानि यत्र दावानलो यत्र तथाब्धि मध्ये तत्र स्थिता त्वं परिपासि विश्वं विश्वेश्वरी त्वं परिपासि विश्वं विश्वात्मिका धारयसीह विश्वं विश्वेश्वन्द्या भवती भवन्ति विश्वाश्रयाये त्वयि भक्तिनम्राः देवी प्रसीद परिपालय नोरिभीतेर्नित्यं यथा सुरवधा ददुनैव सद्यः पापानि सर्वजगतां प्रशमन्नयाशु उत्पातपाकजनितांशमहोपसर्गान् प्रणतानां प्रसीदत्वं देवी विश्वार्तिहारिणी त्रैलोक्यवासिनामीड्ये लोकानां वरदा भव देव्युवाच वरदाहं सुरगणा वरयं मनसेच्छत तं वृणुध्वं प्रयच्छामि जगतामुपकारकं देवा ऊचुः सर्वा बाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनं देव्युवाच वैवस्वतेऽन्तरे प्राप्ते अष्टाविंशतिमे युगे शुम्भो निशुम्भश्चैवान्या उत्पत्स्येते महासुरौ नन्दगोपगृहे जाता यशोदागर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरप्यतिरौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्तांश्च दानवान् भक्षयन्त्याश्च तानुग्रान् वैप्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति दाडिमी कुसुमोपमाः ततो मां देवताः स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ति सततं रक्तदन्तिकां भूयश्च शतवार्षिक्यामनावृष्ट्यामनम्भसि मुनिभिः संस्मृता भूमौ सम्भविष्याम्ययोनिजा ततश्चतेन नेत्राणां निरीक्षिष्याम्यहं मुनीन् कीर्तयिष्यन्ति मनुजाः शताक्षीमिति मां ततः ततोऽहमखिलं लोकमात्मदेहसमुद्भवैः भरिष्यामि सुराः शाकैरावृष्टेः प्राणधारकैः भरिष्यामि सुराः शाकैरावृष्टेः प्राणधारकैः शाकम्मरीति विख्यातिं तदा यास्याम्यहं भुवि शाकम्मरीति विख्यातिं तदा यास्याम्यहं भुवि तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरं दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमौ रूपं कृत्वा हिमाचले रक्षांसि भक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्तोष्यन्त्यानम्रमूर्तयः भीमादेवीति विख्यातिं तन्मे नाम भविष्यति यदा अरुणः
साख्यस्त्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा संख्ये षट्पदं त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरं भ्रामरीति च माल्लोकास्तदा स्तोष्यन्ति सर्वतः इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तदावतीर्याहं करिष्याम्यरि संशयम् मार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये नारायणी स्तुतिर्नामैकादशः ॐ विद्युद्दाम समप्रभां मृगपतिस्कन्दस्थितां भीषणां कन्याभिः करवालकेटविलसद्धस्ताभिरासेवितां हस्तैश्चक्रगदासिकेटविशिकांश्चापङ्गुणन्तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे देवीवाच एभिस्तवैश्च मां नित्यं स्तुष्यते यः समाहितः तस्याहं सकलां बाधां शमयिष्याम्य संशयं मधुकैटवनाशैञ्च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वद्वधौ शुम्भनिशुम्भयोः अष्टम्यायञ्च चतुर्दशान् नवम्यायञ्चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमं न तेषां दुष्कृतं किञ्चिद्दुष्कृतोत्थान चापदः भविष्यति न दारिद्र्यं न चैवेष्टव्योजनम् शत्रुभ्यो न भयन्तस्य दस्युतो वानराजतः न शस्त्रानलतो यौघात् कदाचित् सम्भविष्यति तस्मान् ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यञ्च सदा भक्त्या परं स्वस्त्यैनं महत् उपसर्गान् शेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पातं माहात्म्यं शमयेन्मम यत्रैतत् पठ्यते सम्यं नित्यमायतने मम सदा न तद्विमोक्ष्यामि सौनिध्यं तत्र मे स्थितं बलिप्रदाने पूजायामग्निकार्ये महोत्सवे सर्वं ममैतन्माहात्म्यमुच्चार्यं श्राव्यमेव च जानता जानता वापि बलिपूजायथा कृतां प्रतीक्षिष्याम्यहं प्रीत्या वन्युहोमं तथा कृतं शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वा बाधा विनिर्मुक्तो धनधान्यसमन्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैतन्माहात्म्यं तथा चोत्पत्तयः शुभाः पराक्रमैञ्च युद्धेषु जायते निर्भयः पुमान् रिपवः संशयञ्यान्ति कल्याणञ्चोपपद्यते नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वतां शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने गृहपीडासु चोग्रासु माहात्म्यं शृणुयान् मम उपसर्गाः शमयान्ति गृहपीडाश्च दारुणाः दुःस्वप्नैञ्च नृभिर्दृष्टौ सुस्वप्नमुपजायते बालग्रहा विभूतानां बालानां शान्तिकारकं सङ्घातभेदे च नृणां मैत्रीकरणमुत्तमम् दुर्वृत्तानां शेषाणां बलहानिकरं परं रक्षो भूतपिशाचानां पठनादेव नाशनम् सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकं सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकं पशुपुष्पार्घ्यधूपैश्च गन्धदीपैस्तथोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैर्हर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेणया प्रीतिर्मे क्रियते सास्मिन् सकृदुच्चरिते श्रुते श्रुतं हरति पापानि तथा आरोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिबर्हणं तस्मिन् श्रुते वैरिकृतं भयं पूसान्न जायते युष्माभिः स्तुतयो याश्च याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्तु शुभां मतिम् अरण्ये प्रान्तरे वापि दावाग्निः परिवारितः दस्युभिर्वावृतः शून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वावनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो वध्यो बन्धगतोऽपि वा आघूर्णितो वा वातेन स्थितः
पोते महार्णवे पतस्सु चापि शस्त्रेषु संग्रामे भृशदारुणे सर्वा बाधासु घोरासु वेदनाभ्यर्दितोऽपि वा स्मरन् ममैतच्चरितं नरो मुच्येत संकटात् मम प्रभावात् सिंहाद्यादस्य वो वैरिणस्तथा दूरादेव पलायन्ते स्मरतश्चरितं मम ऋषिवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतां सर्वदेवानां तत्रैवान्तरधीयत तेऽपि देवा निरातङ्काः स्वाधिकारान्यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरिपौयुधि जगद्विध्वंसके तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषाः पातालमाययुः निशुम्भे च महावीर्ये शेषाः पातालमाययुः एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय कुरुते भूप जगतः परिपालनं तयैतन्मुह्यते विश्वं सैव विश्वं प्रसूयते सा याचिता च विज्ञानं तुष्टा रुद्धिं प्रयच्छति व्याप्तं तयैतत्सकलं ब्रह्माण्डं मनुजेश्वर महादेव्या महाकाली महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यच स्थितिं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मीर्वृद्धिप्रदा गृहे सैवाभावे तथा लक्ष्मीर्विनाशाय उपजायते स्तुता संपूजिता पुष्पैर्गन्धधूपादिभिस्तथा ददाति वित्तं पुत्रांश्च मतिं धर्मे तथा शुभाम् मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देव्याश्चरितमाहात्म्ये भगवती वाक्यं द्वादशः ॐ ऋषिरुवाच एतत्ते कथितं भूप देवी माहात्म्यमुत्तमम् एतत्ते कथितं भूप देवी माहात्म्यमुत्तमम् एवं प्रभावा सा देवी ययैदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमिष्यन्ति चापरे तामुपैहि महाराज शरणं परमेश्वरीम् आराधिता सैव नृणां भोगस्वर्गापवर्गदा मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरथः स नराधिपः प्रणिपत्य महाभागं तं ऋषिं संशितव्रतम् निर्विण्णोति ममत्वेन राज्यापहरणेन च जगाम सद्यस्तपसे स च वैश्यो महामुने सन्दर्शनार्थमम्बाया नदीपुलिनमास्थितः स च वैश्यस्तपस्तेऽपि देवी सूक्तं परञ्जपन् तौ तस्मिन् पुलिने देव्याः कृत्वा मूर्तिं महीमयीम् अर्हणाञ्च क्रतुस्तस्याः पुष्पधूपाग्नितर्पणैः निराहारौ यतात्मानौ तन्मनस्कौ समाहितौ ददतुस्तौ बलिञ्चैव निजगात्रासुरुक्षितम् एवं समाराधयतो स्त्रिभिर्वर्षैर्यतात्मनोः परितुष्टा जगद्धात्री प्रत्यक्षं प्राह चण्डिका देव्युवाच यत्प्रार्थ्यते त्वया भूप त्वया च कुलनन्दन मत्तस्तत्प्राप्यतां सर्वं परितुष्टा ददामि ते मार्कण्डेय उवाच ततो वव्रे नृपो राज्यमभिभ्रंशन्यजन्मनि अत्रैव च निजं राज्यं हतशत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानौ वव्रे निर्विण्णमानसः ममेत्यहमिति प्राज्ञः सङ्गविच्युतिकारकं देव्युवाच स्वल्पैरहोभिर्नृपते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपूनस्खलितं तव तत्र भविष्यति मृतश्च भूयः सम्प्राप्य जन्मदेवाद्विवस्वतः सावर्णिको मनुर्नाम भवान् भुवि भविष्यति वैश्यवर्य त्वया यश्च वरोऽस्मत्तोऽभिवाञ्छितः तं प्रयच्छामि संसिद्ध्यै तव ज्ञानं भविष्यति मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाभिलषितं वरं बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता एवं देव्या वरं लब्ध्वा सुरथः क्षत्रियर्षभः सूर्याज्जन्मसमासाद्य सावर्णिर्भविता मनुः पुनः
इति दत्वोतयोर्देवी यथाभिलषितं वरं बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता एवं देव्या वरं लब्ध्वा सुरथः क्षत्रियर्षभः सूर्याज्जन्मसमासाद्य सावरणिर्भविता मनुः क्लीं औं श्री मार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये सुरथवैश्ययोर्वरप्रदानं नाम त्रयोदशः अथोत्तरन्यासाः ओं खड्गिनी शूलिनी घोरागदिनी चक्रिणी तथा शंखिनी चापिनी बाण भुशुंडी परिघायुधा अंगुष्टाभ्यां नमः हृदयाय नमः ओं शूलेन पाहिनो देवी पाहि खड्गेन चांबिके घंटास्वनेन नः पाहि चापज्जानेस्वनेन च तर्जनीभ्यां नमः शिरसे नमः ओं प्राच्यावरक्षप्रतीच्यायं च चंडिके रक्षदक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तथेश्वरी मध्यमाभ्यां नमः शिखायै नमः ओं सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यन्तघोराणि तैरक्षास्मांस्तथा भुवम् अनामिकाभ्यां नमः कवचाय नमः ओं खड्गशूलगदादीनी यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनी तैरस्मान् रक्ष सर्वतः कनिष्ठिकाभ्यां नमः नेत्राभ्यां नमः ओं सर्वस्वरूपे सर्वेशे सर्वशक्तिस्समन्विते भयेभ्यस्त्राहिनो देवी दुर्गे देवी नमोऽस्तु ते करतलकरपृष्ठाभ्यां नमः अस्त्राय नमः अथ ध्यानम् विद्युत्तामसमप्रभां मृगपतिस्कन्दस्थितां भीषणां कन्याभिः करवालकेटविलसद्धस्ताभिरासेवितां हस्तैश्चक्रधरासिकेटविशिखांश्चापङ्गुणन्तर्जनीं बिभ्राणामनलात्मिकां शशिधरान् दुर्गां त्रिनेत्रां भजे ॐ अथ तांत्रिकं देवी सूक्तं नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणताः स्मतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः जात्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः कल्याण्यै प्रणतां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूभृतां लक्ष्म्यै शर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता
नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कांतिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रांतिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्त्यै देव्यै नमो नमः। चितिरूपेण या कृत्स्नमेतद्व्याप्यस्थिता जगत्। नमस्तस्यै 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 नमो नमः। स्तुतासुरैः पूर्वमभीष्टसंश्रयात्तथा सुरेन्द्रेण दिनेषु सेविता। करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चापदः। या साम्प्रतं चोद्धतदैत्यतापि तैरस्माभिरीशा च सुरैर्नमस्यते। या च स्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः। इति देवी सूक्तं पठित्वा अष्टोत्तरशतं नवार्णजपं कृत्वा तदुत्तरन्यासान् विधाय गुह्यातिगुह्यगोप्त्री त्वं गृहाणास्मत्कृतं जपं सिद्धिर्भवतु मे देवि त्वत्प्रसादान् महेश्वरी। एवं पठित्वा देव्या वामहस्ते जपं निवेदयेत्। ॐ ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे। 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 ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे।
ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे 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 ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे
ओं ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओं ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओं ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओं ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओं ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओं ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओं ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओं ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओं ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओं ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओं ऐं ह्रीं क्लीं चामुण्डायै विच्चे ओं। अथ प्राधानिक रहस्यम्। ओम अस्य श्री सप्तशती रहस्य त्रयस्य ब्रह्म विष्णु रुद्रा ऋषयः महाकाली महालक्ष्मी महासरस्वती तुलजा भवानी देवताः अनुष्टुप छंदः नवदुर्गा महालक्ष्मीर्बीजं श्रीयु शक्तिः ममाभीष्ट फलसिद्धये सप्तशती पाठान्ते जपे विनियोगः। राजुवाच भगवन्नवतारामे चंडिकायास्त्वयोदिताः एतेषां प्रकृतिं ब्रह्म प्रधानं वक्तुमर्हसि आराध्यन्मया देव्याः स्वरूपं येन वै द्विज विधिना ब्रूहि सकलं यथावत् प्रणतस्य मे। ऋषिर्वाच इदं रहस्यं परममनाख्येयं प्रचक्षते भक्तोऽसीति न मे किञ्चित् तवावाचन्नराधिप सर्वस्याद्या महालक्ष्मी स्त्रिगुणा परमेश्वरी लक्ष्या लक्ष्यस्वरूपा सा व्याप्यकृत्स्नौ व्यवस्थिता मातुलिङ्गं गदाङ्खेटम् पानपात्रैंच बिभ्रति नागल्लिङ्गैंच योनिंच बिभ्रति नृपमूर्धनि तप्तकाञ्चन वर्णाभा तप्तकाञ्चन भूषणा शून्यं तदखिलं स्वेन पूरयामास तेजसा शून्यं तदखिलं लोकं विलोक्य परमेश्वरी बभार रूपम परन्तमसा केवलेन हि सा भिन्नाञ्जन सङ्काशा दौष्ट्राञ्चित वरानना विशालोचना नारी बभूव तनु मध्यमा खड्गपात्र शिरः खेटैरलङ्कृत चतुर्भुजा कबन्धहारं शिरसा बिभ्राणा हि शिरःस्रजं सा प्रोवाच महालक्ष्मीस्तामसीं प्रमदोत्तमां ददामि तव नामानि यानि कर्माणि तानि ते महामाया महाकाली महामारी क्षुधातृषा निद्रातृष्णा चैकवीरा कालरात्रिरद्रुत्यया इमानि तव नामानि प्रतिपाद्यानि कर्मभिः एभिः कर्माणि ते ज्ञात्वा योधीते सोष्णुते सुखं तामित्युक्त्वा महालक्ष्मीः स्वरूपमपरन्नृप सत्त्वाख्येनातिशुद्धेन गुणेनेन्दुप्रबन्धदौ अक्षमालाङ्कुशधरा वीणापुस्तकधारिणी सा बभूववरा नारी नामान्यस्यै च साददौ महाविद्या महावाणी भारती वाक्सरस्वती आर्या ब्राह्मी कामधेनुर्वेदगर्भा सुरेश्वरी अथोवाच महालक्ष्मीर्महाकाली सरस्वतीं युवाञ्जनयतां देव्यौ मिथुने स्वानुरूपतः इत्युक्त्वा ते महालक्ष्मीः ससर्ज मिथुनौ स्वयं हिरण्यगर्भौ रुचिरौ स्त्रीं पूसौ कमलासनौ ब्रह्मन् विधे विरञ्चेति धातरित्याह तन्नरं श्रीः पद्मे कमले लक्ष्मीत्याह माता स्त्रियैञ्च तां महाकाली भारती च मिथुने सृजतः सः एतयोरपि रूपाणि नामानि च वदामि ते नीलकण्ठं रक्तबाहुं श्वेताङ्गं चन्द्रशेखरं जनयामास पुरुषं महाकालीं सितां स्त्रियं सरुद्रः शङ्करस्थाणुः कपर्दी च त्रिलोचनः त्रयी विद्या कामधेनुः सा स्त्री भाषा स्वराक्षरा सरस्वती स्त्रियं गौरीं कृष्णं च पुरुषं नृप जनयामास नामानि तयोरपि वदामि ते विष्णुः कृष्णो ऋषिकेशो वासुदेवो जनार्दनः उमा गौरी सती चण्डी सुन्दरी सुभगा शुभा एवं युवतयः सद्यः पुरुषत्वं प्रपेदिरे च
चक्षुष्मन्तून् पश्यन्ति नेतरे तद्विदो जनाः ब्रह्मणे प्रददौ पत्नीं महालक्ष्मीर्नृपत्रयीं रुद्राय गौरीं वरदां वासुदेवाय च श्रियं स्वरया सह सम्भूय विरञ्चोण्डमजीजनत् बिभेद भगवान् रुद्रस्तद्गौर्या सह वीर्यवान् अण्डमध्ये प्रधानादि कार्य जातम भूनृप महाभूतात्मकं सर्वं जगत् स्थावर जंगमं पुपोष पालयामास तल्लक्ष्म्या सह केशवः महालक्ष्मीरेव मजा राजन् सर्वेश्वरेश्वरी निराकारा च साकारा सैव नानाभिधानभृत् नामान्तरैर्निरूप्यैषा नाम्ना नान्येन केनचित् मार्कण्डेयपुराणे प्राधानिकं रहस्यम् अथ वैकृतिकं रहस्यम्। ऋषिर्वाच त्रिगुणा तामसी देवी सात्विकी या त्वयोदिता सा शर्वा चण्डिका दुर्गा भद्रा भगवतीर्यते योगनिद्रा हरेरुक्ता महाकाली तमोगुणा मधुकैटवनाशार्थं यान्तुष्टा वाम्बुजासनः दशवक्त्रा दशभुजा दशपादाञ्जनप्रभा विशालया राजमाना त्रिंशल्लोचनमालया स्फुरद्दशनदंष्ट्रा सा भीमरूपापि भूमिप रूपसौभाग्यकान्तीनां सा प्रतिष्ठा महाश्रियां खड्गबाणगदाशूलशङ्खचक्रभुषुण्डिभृत् परिघङ्कारमुखं शीर्षन्निश्चोतद्रुधिरन्दधौ एषा सा वैष्णवी माया महाकाली दुरत्यया आराधिता वशीकुर्यात् पूजा कर्तुश्चराचरं सर्वदेवशरीरेभ्यो याविर्भूतामित प्रभा त्रिगुणा सा महालक्ष्मी साक्षान्महिषमर्दिनी श्वेतानना नीलभुजा सुश्वेतस्तनमण्डला रक्तमध्या रक्तपादा रक्तजङ्घोरुन्मदा सुचित्रजघना चित्रमाल्याम्बरविभूषणा चित्रानुलेपना कान्तिरूपसौभाग्यशालिनी अष्टादशभुजा पूज्या सा सहस्रभुजा सती आयुधान्यत्र वक्ष्यन्ते दक्षिणाधः करक्रमात् अक्षमाला च कमलं बाणोऽसि कुलिशङ्गदा चक्रं त्रिशूलं परशु शङ्खो घण्टा च पाशकः शक्तिर्दण्डश्चर्मचापं पानपात्रं कमण्डलुः अलङ्कृतभुजामेभिरायुधैः कमलासनां सर्वदेवमयीमीषां महालक्ष्मीमिमान्द्रुप पूजयेत् सर्वलोकानां सदेवानां प्रभुर्भवेत् गौरीदेहात् समुद्भूता या सत्त्वैकगुणाश्रया साक्षात् सरस्वती प्रोक्ता शुम्भासुरनिबर्हिणी ददौ चाष्टभुजा बाणान् मुसलं शूलचक्रभृत् शङ्खं घण्टाल्लाङ्गलैञ्च कार्मुकं वसुधाधिप एषा सम्पूजिता भक्त्या सर्वज्ञत्वं प्रयच्छति निशुम्भमथिनी देवी शुम्भासुरनिबर्हिणी इत्युक्तानि स्वरूपाणि मूर्तीनान्तव पार्थिव उपासनैञ्जगन्मातुः पृथगासान् निशामय महालक्ष्मीर्यदा पूज्या महाकाली सरस्वती दक्षिणोत्तरयोः पूज्ये पृष्ठतो मिथुनत्रयं विरञ्ची स्वरया मध्ये रुद्रो गौर्या च दक्षिणे वामे लक्ष्म्या ऋषिकेश पुरतो देवतात्रयम् अष्टादशभुजा मध्ये वामे चास्या दशानना दक्षिणेष्टभुजा लक्ष्मीर्महतीति समर्चयेत् अष्टादशभुजा चैषा यदा पूज्या नराधिप दशानना चाष्टभुजा दक्षिणोत्तरयोस्तदा कालमृत्यू च सम्पूज्यौ सर्वारिष्टप्रशान्ते यदा चाष्टभुजा पूज्या शुम्भासुरनिबर्हिणी नमास्याः शक्तयः पूज्यास्तदा रुद्रविनायकौ नमो देव्या इति स्तोत्रैर्महालक्ष्मीं समर्चयेत् अवतारत्रयार्चायां स्तोत्रमन्त्रास्तदाश्रयाः अष्टादशभुजा चैषा पूज्या महिषमर्दिनी महालक्ष्मीर्महाकाली सैव प्रोक्ता सरस्वती ईश्वरी पुण्यपापानां सर्वलोकमहेश्वरी महिषान्तकरी येन पूज्य
पूजिता स जगत्प्रभुः पूजयेज्जगतान्धात्रीं चण्डिकां भक्तवत्सलाम् अर्घादिभिरलङ्कारैर्गन्धपुष्पैस्तथोत्तमैः धूपैर्दीपैश्च नैवेद्यैर्नानाभक्ष्यसमन्वितैः रुधिराक्तेन बलिना मांसेन सुरया नृप प्रणामाचमनीयैश्च चन्दनेन सुगन्धिना सकर्पूरैश्च ताम्बूलैर्भक्तिभावसमन्वितैः वामभागे इग्रतो देव्याश्चिन्नशीर्षं महासुरं पूजयेन्महिषय्येन प्राप्तं सायुज्यमीशया दक्षिणे पुरतः सिंहौ समग्रं धर्ममीश्वरं वाहनं पूजयेद्दिव्या धृतं येन चराचरं ततः कृताञ्जलिर्भूत्वा स्तुवीतचरितैरिमैः एकेन वा मध्यमेन नैकेनेतरयोरिह चरितार्थं तु न जपे जपं छिद्रमवाप्नुयात् स्तोत्रमन्त्रैः स्तुवीते मां यदि वा जगदम्बिकां प्रदक्षिणा नमस्कारान् कृत्वा मूर्ध्नि कृताञ्जलिः क्षमापयेज्जगद्धात्रीं मुहुर्मुहुरतन्द्रितः प्रतिश्लोकैञ्च जुहुयात् पायसं तिलसर्पिषा जुहुयात् स्तोत्रमन्त्रैर्वा चण्डिकायै शुभं हविः नमो नमः पदैर्देवीं पूजयेत्सु समाहितः प्रयतः प्राञ्जलिः प्रवाह प्राणानारोप्य चात्मनि सुचिरं भावयेद्देवीं चण्डिकां तन्मयो भवेत् एवं यः पूजयेद्भक्त्या प्रत्यहं परमेश्वरीं भुक्त्वा भोगान्यथा कामं देवी सायुज्यमाप्नुयात् यो न पूजयते नित्यं चण्डिकां भक्तवत्सलां भस्मीकृत्यास्य पुण्यानि निर्दहेत् परमेश्वरी तस्मात् पूजय भूपाल सर्वलोकमहेश्वरीं यथोक्तेन विधानेन चण्डिकां सुखमाप्स्यसि मार्कण्डेयपुराणे वैकृतिकं रहस्यम् अथ मूर्तिरहस्यम् ऋषिर्वाच नन्दा भगवती नाम या भविष्यति नन्दजा सा स्तुता पूजिता ध्याता वशीकुर्याज्जगत्त्रयम् कनकोत्तमकान्तिः सा सुकान्तिकनकाम्बरा देवी कनकवर्णाभा कनकोत्तमभूषणा कमलाङ्कुशपाशाब्जैरलङ्कृतचतुर्भुजा इन्दिरा कमला लक्ष्मीः सा श्रीरुक्माम्बुजासना या रक्तन्तिका नाम देवी प्रोक्ता मया नघ तस्याः स्वरूपं वक्ष्यामि शृणु सर्वभयापहं रक्ताम्बरा रक्तवर्णा रक्तसर्वाङ्गभूषणा रक्तायुधा रक्तनेत्रा रक्तकेशातिभीषणा रक्ततीक्ष्णनखा रक्तदशना रक्तदंष्ट्रिका पतिन्नारिवानुरक्ता देवी भक्तं भजेज्जनं वसुधेव विशाला सा सुमेरुयुगलस्तनी दीर्घौ लम्बावति स्थूलौ तावतीव मनोहरौ कर्कशावति कान्तौ तौ सर्वानन्दपयोनिधि भक्तान् सम्पायेद्देवी सर्वकामदुघौ स्तनौ खड्गपात्रैञ्च मुसलल्लाङ्गलैञ्च बिभर्ति सा आख्याता रक्तचामुण्डा देवी योगेश्वरीति च अनया व्याप्तमखिलैञ्जगत्स्थावरजङ्गमम् इमां यः पूजयेद्भक्त्या स व्याप्नोति चराचरम् अधीतेय इमन्नित्यं रक्तदन्त्या वपुस्तवम् तंसा परिचरेद्देवी पतिं प्रियमिवाङ्गना शाकंभरी नीलवर्णा नीलोत्पलविलोचना गंभीरनाभिस्त्रिवली विभूषिततनूदरी सुकर्कशसमोत्तुङ्गवृत्तपीनघनस्तनी मुष्टिं शिलिमुखैः पूर्णं कमलं कमलालया पुष्पपल्लवमूलादि फलाढ्यं शाकसञ्चयं काम्यानन्तरसैर्युक्तं क्षुत्रुन्मृत्युजरापहम् कार्मुकैञ्च स्फुरत्कान्ति बिभर्ति परमेश्वरी शाकम्भरी शताक्षी स्यात् सैव दुर्गा प्रकीर्तिता शाकम्भरीं स्तुवन्ध्यायन् जपन् सम्पूजयन्नमन् अक्षय्यमश्नुते शीघ्रमन्नपानादि सर्वशः भीमापि नीलवर्णा सा दंष्ट्रादशनभासुरा विशाललोचना नारी वृत्तपीनघनस्तनी चन्द्रहासैञ्चडमरूं शिरः
पात्रैञ्च बिभ्रति एकवीरा कालरात्रि सैवोक्ता कामदास्तुता तेजोमण्डल दुर्धर्षा भ्रामरी चित्रकान्तिभृत् चित्रभ्रमर संकाशा महामारीति गीयते इत्येता मूर्तयो देव्या व्याख्याता वसुधाधिप जगन्मातुश्चण्डिकाया कीर्तिता कामधेनवः इदं रहस्यं परमं नवाच्यं यस्य कस्यचित् व्याख्यानं दिव्यमूर्तीनामधीश्वावहितः स्वयं देव्याध्यानन्तवाख्यातं गुह्याद्गुह्यतरं महत् तस्मात् सर्वप्रयत्नेन सर्वं कामफलप्रदं मार्कण्डेयपुराणेऽखिलांशे मूर्तिरहस्यम् उत्तरविधिः पुनरुत्कीलनमन्त्रजपः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं क्लीं म्रलीं सप्तशतीचण्डिके उत्कीलनं कुरु कुरु नमः ॐ श्रीं महाकाली महालक्ष्मी महासरस्वती तुळजा भवानी देवता प्रीत्यर्थं यंत्रस्थ देवतानां पाठोत्तरांग पंचोपचार पूजनं करिष्ये ॐ अस्य श्रीनवारणमन्त्रस्य ब्रह्मविष्णुरुद्रारुषयः गायत्र्युष्णिगनुष्टुभश्छन्दांसि श्रीमहाकाली महालक्ष्मी महासरस्वती तुळजा भवानी देवताः नन्दाशाकम्भरी भीमा शक्तयः रक्तदन्तिका दुर्गा भ्रामर्यो बीजानि अग्निवायुः सूर्यास्तत्त्वानि श्रीमहाकाली महालक्ष्मी महासरस्वती तुळजा भवानी प्रीत्यर्थं पाठोत्तरांग पूजने विनियोगः मूलमंत्रेण वाहितदेवता संपूज्य अपराधसहस्राणि क्रियन्ते हर्निशं मया दासोऽयमिति मां मत्वा क्षमस्व परमेश्वरि आवाहनं न जानामि न जानामि विसर्जनं पूजायं चैव न जानामि क्षम्यतां परमेश्वरि मंत्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरि यत् पूजितं मया देवि परिपूर्णं तदस्तु मे अपराधशतं कृत्वा जगदम्बेति चोच्चरेत् यां गतिं समवाप्नोति न तां ब्रह्मादयस्सुराः सापराधोऽस्मि शरणं प्राप्तस्त्वायिं जगदम्बिके इदानीमनुकम्प्योऽहं यथेच्छसि तथा कुरु अज्ञानात् विस्मृतेर्भ्रान्त्या यन्न्यूनमधिकं कृतं तत्सर्वं क्षम्यतां देवि प्रसीद परमेश्वरि कामेश्वरी जगन्मातः सच्चिदानन्दविग्रहे ग्रहाणार्चामि मां प्रीत्या प्रसीद परमेश्वरि गुह्यातिगुह्यगोप्त्री त्वं ग्रहाणास्मत्कृतं जपं सिद्धिर्भवतु मे देवि त्वत्प्रसादात् सुरेश्वरी इति देवी क्षमापनस्तोत्रं सम्पूर्णम् इति प्रार्थयामि अनेन पूर्वसङ्कल्पित
कवचार गला कीलक नवारण मंत्राष्टोत्तर शतजप रात्रि सूक्त पठन पूर्व कन देवी सूक्त नवारण मंत्राष्टोत्तर शतजप रहस्य त्रय जपांतौ श्री चंडी सप्तशत्या पाठाख्येन कर्मणा तुळजापुर भवानी प्रियताम ओम ऐं आत्मतत्व शोधयामि नमः। ओम ह्रीं विद्यातत्व शोधयामि नमः। ओम क्लीं शिवतत्व शोधयामि नमः। ओम ऐं ह्रीं क्लीं सर्वतत्व शोधयामि नमः। ओम ऐं आत्मतत्व शोधयामि नमः। ओम ह्रीं विद्यातत्व शोधयामि नमः। ओम क्लीं शिवतत्व शोधयामि नमः। ओम ऐं ह्रीं क्लीं सर्वतत्व शोधयामि नमः। यदक्षरपदभ्रष्टं विसर्गबिन्दुमात्राश्च इति सम्प्रार्थ्य ओं स्वः भुवः भूः ओं इति आसनादो जलमृदा स्वललाटे तिलकं कृत्वा यथा सुखं विहरेदिति शिवम्। अथ कुञ्जिकास्तोत्रम्। ओम अस्य श्री कुञ्जिकास्तोत्रमन्त्रस्य सदाशिवऋषिः अनुष्टुप् छन्दः श्री त्रिगुणात्मिका देवता ओम ऐं बीजम् ओम ह्रीं शक्तिः ओम क्लीं कीलकम् मम सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः। शिव उवाच शृणु देवी प्रवक्ष्यामि कुञ्जिकास्तोत्रमुत्तमम् येन मन्त्रप्रभावेण चण्डीजापः शुभो भवेत्। कवचन्नार्गलास्तोत्रं कीलकन्नरहस्यकम् सूक्तन्नापि वा ध्यानन्न न्यासो न वार्चनम्। कुञ्जिकापाठमात्रेण दुर्गापाठफलं लभेत् अतिगुह्यतरं देवि देवानामपि दुर्लभम्। गोपनीयं प्रयत्नेन स्वयो निरिव पार्वती मारणं मोहनं वश्यं स्तम्भनोच्चाटनादिकं पाठमात्रेण संसिद्ध्येत् कुञ्जिकास्तोत्रमुत्तमम्। ॐ श्रूं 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 शं फट् ऐं ह्रीं क्लीं ज्वलौज्ज्वल प्रज्वल ह्रीं ह्रीं क्लीं श्रावय श्रावय शापन्नाशय नाशय श्रीं श्रीं जुं सश्रावयादय स्वाहा। ॐ श्लीं हूं क्लीं ग्लां जुं सज्ज्वलौज्ज्वल मन्त्रं प्रगलहं सं लं क्षं फट् स्वाहा। नमस्ते रुद्ररूपायै नमस्ते मधुमर्दिनी नमस्ते कैटभनाशिन्यै नमस्ते महिषार्दिनी नमस्ते शुम्भहन्त्र्यै निशुंभासुरसूदिनी नमस्ते जागृते देवी जपे सिद्धिं कुरुष्व मे। अहंकारी सृष्टिरूपिण्यै ह्रलिङ्कारी प्रतिपालिका क्लीं काली कालरूपिण्यै बीजरूपे नमोस्तुते। चामुंडा चंडरूपा च यैंकारी वरदायिनी विच्छेत्वभेदा नित्यं नमस्ते मंत्ररूपिणी। धाम धीम धूम दुर्जटे पत्नी वाम वीम भूम वागीश्वरी तथा क्राम क्रीम क्रूम कुंजिका देवी श्याम शीम शूम मे शुभं कुरु। हूं हूं हूंकार रूपायै जाम जीम जूम भालनादिनी भ्राम भ्रीम भ्रूम भैरवी भद्रे भवान्यै ते नमो नमः। ओं अं कं चं टं तं पं सां विदुरां विदुरां विमर्दय विमर्दय ह्रीं क्षां क्षीं श्रीं जीवय जीवय त्रोटय त्रोटय जम्मय जम्मय दीपय दीपय मोचय मोचय हूं फट् जां पौषट् ऐं ह्रीं क्लीं रञ्जय रञ्जय संजय संजय गुंजय गुंजय वन्दय वन्दय भ्रां भ्रीं भ्रूं भैरवी भद्रे संकुच संचल त्रोटय त्रोटय म्लीं स्वाहा। पां पीं पूं पार्वती पूर्णा खां खीं घुं खेचरी तथा म्लां म्लीं लूं मूलविस्तीर्णा कुञ्जिकास्तोत्रहेतवे। अभक्ताय न दातव्यं गोपितं रक्ष पार्वती विहीना कुञ्जिका देव्याय सप्तशतीं पठेत्। न तस्य जायते सिद्धिरण्ये रुदितयथा श्रीरामरतन्त्रे ईश्वर पार्वती संवादे कुञ्जिकास्तोत्रं सम्पूर्णम्। दुर्गापदुद्धारस्तोत्रम्। नमस्ते शरण्ये शिवे सानुकंपे नमस्ते जगद्व्यापिके विश्वरूपे नमस्ते जगद्वंद्यपादारविन्दे नमस्ते जगत्तारिणी त्राहि दुर्गे नमस्ते जगच्चिन्त्यमानस्वरूपे नमस्ते महायोगिनी ज्ञानरूपे नमस्ते नमस्ते सदानन्दरूपे नमस्ते शरण्ये शिवे सानुकंपे।
अनाथस्य दीनस्य तृष्णातुरस्य भयार्तस्य भीतस्य बद्धस्य जन्तोः त्वमेका गतिर्देवी निस्तारकर्त्री नमस्ते जगद्व्यापिके विश्वरूपे अरण्ये रणे वारुणे शत्रुमध्ये नले सागरे प्रांतरे राजगेहे त्वमेका गतिर्देवी निस्तार नौका नमस्ते जगद्वंद्यपादारविन्दे अपारे महादुस्तरे त्यंतघोरे विपत्सागरे मज्जतो देहभाजाम् त्वमेका गतिर्देवी निस्तार हेतुर्नमस्ते जगत्तारिणी त्राहि दुर्गे नमश्चण्डिके चण्ड दुर्दण्डलीला समुत्खण्डिता खण्डिता शेषशत्रो त्वमेका गतिर्देवी निस्तार बीजन् नमस्ते जगच्चिन्त्यमानस्वरूपे त्वमेवागभावा धृता सत्यवादिर्न जाता जिता क्रोधनात् क्रोधनिष्ठा इडा पिङ्गला त्वं सुषुम्ना च नाडी नमस्ते महायोगिनी ज्ञानरूपे नमो देवी दुर्गे शिवे भीमनादे सरस्वत्यरुन्दत्यमोघस्वरूपे विभूति शचीकालरात्रिस्सती त्वन्नमस्ते नमस्ते सदानन्दरूपे शरणमसि सुराणां सिद्धविद्याधराणां मुनिमनुजपशूनां दस्युभिस्रासितानां नृपतिग्रहगतानां व्याधिभिः पीडितानां त्वमसि शरणमेका देवी दुर्गे प्रसीद इदं स्तोत्रं मया प्रोक्तमापदुद्धारहेतुकं त्रिसन्ध्यमेकसन्ध्यं वा पठनाद् घोरसङ्कटात् मुच्यते नात्र सन्देहो भुवि स्वर्गे रसातले सर्वं वा श्लोकमेकं वा यः पठेद् भक्तिमान् सदा स सर्वदुष्कृतं त्यक्त्वा प्राप्नोति परमं पदं पठनादस्य देवेशि किन्न सिद्ध्यति भूतले स्तवराजमिमं देवि संक्षेपात् कथितं मया इति श्री सिद्धेश्वरी तंत्रे उमा महेश्वर संवादे श्री दुर्गापदुद्धार स्तोत्रं संपूर्णम्।